नंदाशक्त्या रक्तदंतिका बीजम अग्निस्तत्वं ऋग्वेद स्वरूपं श्री महाकाल प्रीत्यर्थे जपे पाठे होमे विनियोगः। ओम नमश्चंडिकाय आहुति आपता जाओ। मार्कंडेय उवाच स्वाहा। खड्गम ओम सावर्णे सूर्यतनयो यमुनो कथ्यतेष्टमः निशामय तदुत्तते विस्तराद्गतो मम स्वाहा। महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभाग सावर्णेस्तनयोर्वहे स्वाहा। स्वारोचिषेन्द्रे पूर्वां निद्रवंशा समुद्भवा सूरथो नाम राजा भोट नमस्ते सिद्धिमण्डले स्वाहा। यदा प्रजा सम्यक् प्रजापुत्राणि वोरसान् बभूव शत्रवो भूपार्गोलाविध्वंसिनस्तदा स्वाहा। तस्य ते रामपद्युद्धामति प्रबलदण्डिनः न्यूनेरपि सतिर्युद्धे गोलाविध्वंसिभिर्जितः स्वाहा। ततः स्वपुरमायादो निजदेशाधिपो भवताक्रान्तः स महाभागस्ते सदा प्रबलारिभिः स्वाहा। अवाद्यैर्बलिभिर्दुष्टे दुर्बलस्य दुरात्मभिः कोशो बलं चापरतरं तत्रापि स्वापुरे ततः स्वाहा। ततो मृग्य व्याजेन तस्वाम्य स्वभूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स्वाहा। स्वतन्त्राश्रममुद्राशेद्बीजवर्यस्य मेधसा प्रशान्तस्वावदाकिरणं मुनिशिष्योपशोभितां स्वाहा। ततो कञ्चित् सकालं च मुनिनाथेन सत्कृतः इतश्चेतश्च विचरं तस्मिन् मुनिवराश्रमे स्वाहा। सोचिन्ते तदा तत्र ममद्वाक्रोट्टचेतनः मत्पर्वेः पालितं पर्वं मया हीनं पुरं हितात् स्वाहा। मद्वृत्ते सदुरुत्ते धर्मदोपाल्यते न वा न जाने स प्रधानो मे शूरास्ते सदा मदः स्वाहा। मम वैरीव संयाता कान् भोगानोपलप्यते ये ममानुगता नित्यं प्रसादादनभोजनैः स्वाहा। मनोवृत्तं ध्रुवं तेद्य कुर्वन्त्यन्यमहिभृतम् असंयोगशीलस्ते कुर्वद्भिः सततं व्ययं स्वाहा। सञ्चिता सोति दुःखेन क्षयं घोषो गमिष्यति एतच्चान्यत् सततं चिन्तयामास पार्थिवः स्वाहा। तत्र विप्राशमभ्येषो वैश्यमेकं ददर्श पुष्टं तेन कस्त्वं भो हेतुश्चागमनेत्रकः स्वाहा। अशोका इव गतमादं दुर्वना इव लक्षजैत्याकरणावदत्तस्य भूपतेः प्रणयोदितां स्वाहा। प्रत्युवाच सतं वैश्य प्रश्रयावनतो नृपां स्वाहा। श्रीवैश्यवाद स्वाहा। समाधिर्नाम वैश्योः मत्पुन्नोदन्नां कुले स्वाहा। पुत्रदारेण धनलोपाद साधुभिः विहीनश्च धनिर्दारे पुत्रराधाय वेदनां स्वाहा। वनामभ्यागतो दुःखी निरतश्चाप्तबन्धुभिः सोऽहं न वेत्मि पुत्राणां कुशलात्मिकां स्वाहा। प्रवृत्तिं स्वजनानां च दारुणां च त्रसन्तिता किं तेषां गृहे क्षेममक्षेमं किं नु सम्प्रदां स्वाहा। कथं किं नु सद्वृत्ता दुर्वृत्ता किं नु मे सुतः स्वाहा। ॐ राधुवाद स्वाहा। ये नरस्तोपं लुब्धैः पुत्रदारादिभिर्धनैः स्वाहा। तेषु किं भवता स्नेहमनुबध्नाति मानसां स्वाहा। वैश्य उवाच स्वाहा। एवमेतद्यथा प्राह भवानस्मद्गतं वचः स्वाहा। किं करोमि न बध्नाति मम निष्ठुरतां मनः ये सत्यज पितृस्नेहं धनलुब्धे निराकृतः स्वाहा। पति स्वजनहर्दं च हर्दितेष्वेव मे मनः किमेतान्नाभिजानामि जानन्नापि महामते स्वाहा। यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृतमे निश्वासो धर्मणस्यं च जायते स्वाहा। करोमि किं यन्न मनस्ते स्वप्रीतिषु निष्ठुरां स्वाहा। मार्कण्डेय उवाच स्वाहा। ततस्थो सहितो विप्रातं मुनिसमुपस्थितो स्वाहा। समाधिर्नाम वैश्योऽसोऽथ च पार्थिवसत्तमा कृत्वा तूतो यथा न्यायं यथारं तेन संविदं स्वाहा। उपविष्टो कथाकार्यो चक्रुतर्वैश्य पार्थिवो स्वाहा। राजोवाच स्वाहा। भगवन् वामहं मृष्टुमिच्छाम्येकं वदस्वदात् स्वाहा। दुःखाय यन्मनसः स्वच्चिताय तथा विनामवत्तं गतराज्यस्य राज्यङ्गेषु अखिलेष्वपि स्वाहा। जानोपि यथाग्नस्य किमेतन्मोनि सत्तम अयं जानि कृते पुत्रे दारे वृत्तिस्ततोञ्जितः स्वाहा। स्वजनेन सत्यक्तः तेषु आदि तथाप्यति एवमेष तथाहं च द्वाव्यन्त्यन्त्यदुःखितौ स्वाहा। पृष्ठदोषेऽपि विषये मम तवाकृष्टमानसो तत्किमेतन्महाभागो यन्मोहज्ञानिनोरपि स्वाहा। समास्य च भवत्येषा विवेकानन्दस्य मूढता स्वाहा। ॐ ऋषिरुवाच स्वाहा। ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे स्वाहा। विषयश्च महाभागो याति चैवं पृथक् पृथक् दिवान्तः प्राणिनः केचिद्रात्राबन्धास्तथा परे स्वाहा। केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदुष्टो यः ज्ञानो मनुजो सत्य किं तु तेन हि केवलं स्वाहा। यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं जातं मनुष्याणां यत्तेषां मूकपक्षिणां स्वाहा। मनुष्याणां च यत्तेषां तुल्यमन्य ततोद्भयोः ज्ञाने
પિતॄણાન્યપि સતિ પશ્યन्तान् પતંગાन् च वचञ्चुषु स्वाहा गणमोक्षाद्रुतान् मोहात् पीड्यमानान् पिक्षुदामानुषामनुजव्याघ्रसाभिलाषः सुतान् प्रति स्वाहा लोभात् प्रत्युपकाराय रणत्वान् किं न पश्यसि तथापि ममता वर्ते मोहकृते निपातितः स्वाहा महामाया प्रभावेण संधारस्थितिकारणादन्नाद्रा विस्मयकार्यो योगनिद्रा जगत्पतेः स्वाहा माया हरश्चैषा तया सम्मोयते जगद्ज्ञानिना भविचेतांसि देवी भगवती हि सा स्वाहा बलादाकृष्य मोहाया महामाया प्रयच्छते तया विसृजते विश्वां जगते तच्चराचरं स्वाहा शैषा विसन्ना वरदानुणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी स्वाहा संसारबन्धहेतुर्जयसेव सर्वेश्वरेश्वरी स्वाहा राजोवाच स्वाहा भगवान् काहि सा देवी महामायेति यं भवान् स्वाहा प्रविधि कथमुत्पन्ना सा कर्मास्य च किं द्विजो यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा स्वाहा सर्वं श्रोतुमिच्छामि त्वद्दो ब्रह्मा विदाम्बरा स्वाहा ऋषिरुवाच स्वाहा नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ददां स्वाहा तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा स्वाहा उत्पन्नेति तदा लोके सा नित्याप्या विधीयते योगनिद्रां यदा विष्णुर्जगत्ये कारणवीकृते स्वाहा अस्तिर्यशेषमपजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरो घोरो विख्यातो मधुकैटभौ स्वाहा विष्णुकर्णामलोद्भूतो हन्तुं ब्रह्माण्डमुद्यतो स नाभिकमले विष्णुसुतो ब्रह्मा प्रजापतिः स्वाहा दृष्ट्वा तावसुरो चोग्रो प्रसुप्तं च जनार्दनं तुष्ट्वा योगनिद्रातामेकाग्रहृदय स्थितः स्वाहा विबोधनार्थाय हरिर्हन्निद्रा कृतालयां विश्वेश्वरीं जगद्धात्रीं संहारकारिणीं स्वाहा नितरां भगवतीं विष्णुरतुलां तेजसप्रभुः स्वाहा ॐ ब्रह्मोवाच स्वाहा ॐ त्वं स्वाहा त्वं सुधा त्वं हे वषट्कार स्वरात्मिका स्वाहा सुधातुमक्षरे नित्ये धामात्रात्मिका सिद्धार्धमात्रासिधा नित्यायानुच्चार्या विशेषतः स्वाहा त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि यद्धार्यते विश्वं त्वयि यत्सृजते जगत् स्वाहा तद्बल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टो शुद्धिरूपा त्वां स्थितिरूपा च पालने स्वाहा तथा सम्बन्धिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः स्वाहा महामोहा च भवति महादेवी महासुरी प्रकृते त्वं च सर्वस्य गुणत्रय विभाविनी स्वाहा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा स्वाहा लज्जा पुष्टिस्तदा दृष्टि त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा स्वाहा शङ्किनी चापिनी बाण भुषुण्डी पुरिगायुधा सौम्य सौम्यतरा शेष सौम्यभ्यस्वति सुन्दरी स्वाहा पराणां परमात्ममेव परमेश्वरे यज्जगञ्जित्वचिद्वद्दो तदाखिलात्मिके स्वाहा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा या त्वया जगत्षष्टा जगत्पादते यो जगत् स्वाहा सोऽपि निद्रावशं नीताः गत्वां दोदो महेश्वरः विष्णुः शरीरग्रहणमहमीशानेव च स्वाहा कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवे सा त्वमित्थं प्रभावे स्वेरुदारे देवी संसुधा स्वाहा मोहयेतो दुराजरसावसुरो मधुकैटभो प्रभूतं च जगद्भाविनी यदा वच्युतो लघो स्वाहा क्रियतामस्य हन्तुमेतौ महासुरौ स्वाहा ऋषिरुवाच स्वाहा एवं स्तुता तदा देवी तामसी तत्र वेदसा स्वाहा विष्णोः प्रबोधनार्थानि हन्तुं मधुकैटभो निद्रास्य नासिका बाहुर्देभ्यस्तथोरसा स्वाहा निर्गम्यादर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उत्तस्तोतो जगन्नाथस्तया मुक्तो जनार्दनः स्वाहा ये कारणवे हि शयना तथा साध्यदर्शेतो मधुकैटभो दुरात्मानावतिभिर्यपराक्रमौ स्वाहा क्रोधरक्ते क्षणावत्त्वं ब्रह्माणं ऋणतोद्यमो समुत्थाय ततस्ताभ्यमुदे भगवान् हरिः स्वाहा पञ्चवर्षसहस्राणि बाहु प्रहरणो विभुः ताविप्रतिबलोन्मद्धो महामाया विमोहितौ स्वाहा उत्तवन्तवरस्मत्तो व्रियतामिति केशवां स्वाहा श्रीभगवानुवाच स्वाहा वेदामध्यमे तुष्टो मम वद्या उभावपि स्वाहा किमन्येन वरेणात्र एतावृद्धिवृतं मम स्वाहा ऋषिरुवाच स्वाहा वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् स्वाहा विलोक्यताभ्यां गदितो भगवान् कमलक्षणः आं जन्यत्रुर्वि सलिलेन परिप्लुता स्वाहा ऋषिरुवाच स्वाहा तदेत्युक्त्वा भगवता शङ्खचक्रगदावृत्ता कृत्वा चक्रेण वेच्छिन्ने जगने शिरसि तयोः स्वाहा एवमेधा समद्वन्ना ब्रह्मणा दन्ददा स्वयं प्रभाववस्या दिव्यादु भूय शृणु वदाविदेम् ॐ स्वाहा शरणागतदीनार्दा परित्राणापरायणे सर्वशार्दी हरे देवी नारायणी नमोस्तुते स्वाहा जगदम्बारवणमस्तु बोल श्री गुणदेवी मातनी जय अक्षरस्रक्परशं गदेषु कुलिशं पद्मं धनुस्कुण्डिकां दण्डं
दण्डं शक्तिमसिं च चर्मजलं गण्डां सुराभाजनं शूलं पाशसुदर्शने च ददतिमस्ते प्रसन्नाननां सेवे शैर्भमर्दिनी मे महालक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ह्रूर्षिर्वाज स्वाहा देवासुरिमुद्युक्त पूर्णमुग्ध शतम्बुरामैषे सोनामृभे देवानं च पुरन्दरे स्वाहा तत्रासुरेर्महावीर्यैर्देवसैन्यं पराजितां जित्वाजा सकलान् देवानिद्रो भुन्महिषासुरः स्वाहा तदा पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्र शकुध्वजौ स्वाहा महिषासुर्ज्येष्ठितां ते दशा कथयामासुर्देवाविभवविस्तरं स्वाहा सूर्येन्द्रग्नन्देन्दूनां यमस्य वरुणस्य च अन्येषां जातिकारं स स्वयमेवादितिष्ठते स्वाहा स्वर्गानि निराकृता सर्वे तेन देवागणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना स्वाहा एतद्वगतं सर्वममरादेशिष्यं क्षणं व प्रपन्नास्मो वदत्या विचिन्त्यतां स्वाहा चित्तं निशम्य देवानां वदासि मधुसूदनाधिकार कोपं सम्भोष्टा भ्रुकुटिकुटिलानिनौ स्वाहा ततोऽति गोपूर्णस्य चक्रिणो वदनत्ततः निष्क्राममत्तेजो ब्रह्मणः शङ्करस्य च स्वाहा अन्येषां देवदेवानां शक्रादीनां शरीरता निर्गतं धूमहत्तेज सत्यज्ञं समगच्छत स्वाहा अतीव तेजकूटं ज्वलन्तमिरुपर्वतं ददृशुस्ते सुरस्तत्र ज्वालाव्यप्रतिकन्दरं स्वाहा अतुलं तत्र तेज सर्वदेवा शरीरजं मेकसं तदपुन्नारी व्याप्यलोकात्रयं द्विषा स्वाहा यदपुच्छम्भवं तेजस्तेन जायत तन्मुखं यम्येन च भुवनकेशा बाह्वो विष्णुतेजसा स्वाहा सौम्यनस्तनयोर्युग्मं मध्यं चन्द्रेण भवद्वारुणेन जदङ्घोरोणितं बस्ते तथा भुवः स्वाहा ब्रह्मणस्ते सदा पादौ तदुङ्कुर्युगते सदा वसूनां जगदङ्गुल्य कोपेण च नासिका स्वाहा स्यास्तु दन्ताः सम्भूता प्राजापत्यैर्तेजसा नयनद्रिजं जगने तथा पावकते तथा स्वाहा भुवोच संज्ञेयस्तेजः श्रवणावनिलस्य च अन्येषां च देवानां स्तम्भोस्तेषां शिवा स्वाहा तदा समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्यामुदं प्रापूरमरामहिषार्जिताः स्वाहा शूलं शूलादिनिष्कृत्य ददौ तस्येऽपि नागधृक्चक्रं च तवान् कृष्णः समुत्पाद्य वसचक्रतः स्वाहा शङ्खं चावरुणा शक्तिं ददो तस्येवदाशनामार्दो दत्तवाजापं बाणपूर्णे ततेषु ते स्वाहा वज्रमिन्द्र समुत्पाद्य कुलिशादमराधिपः ददौ तस्य सहस्राक्षो घण्टामेरावदाद्गिदात् स्वाहा कालदण्डाद्यमूर्दण्डं पाशं जाम्बूपतिर्ददो प्रजापतिश्चाक्षमालां ददो ब्रह्माकमण्डलों स्वाहा समस्त रोमकूपेषु निजरश्मिन् दिवाकरः कालशब्दवान् खड्गं तस्याचर्म च निर्मलं स्वाहा क्षीरोदश्यामलं मारोमदरे जातसाम्बरे चूडामणिं तथा दिव्या कुण्डले कटकानि च स्वाहा अर्धचन्द्रं ता शुभ्रं केयुरान् सर्वबाहुषु नुपुरो विमलो तद्वद्ग्रैवेय कनुमत्तमं स्वाहा अङ्गुलीयाकरद्दाने समद्दास्वङ्गुलीषु च विश्वकर्मा तदो तस्य परशं जाति निर्मलं स्वाहा अस्त्राणि नेकरूपाणि तथा वेद्यं च दंशनम् अमलान् पङ्कजां मालां शिरसिरसि चापरां स्वाहा तज्जलदिस्तस्य पङ्कजं जाति शोभनं हिममानवाहनं सिंहं रत्नानि विविधानि च स्वाहा ददाव शून्यं सूर्यापानपत्रं नाधिपः शेषस्य सर्वनागेशो महामणि विभूषितं स्वाहा नागहारं ददो तस्य दत्येय पृथिवीमिमामन्येरपे सुरर्देवे भूषणैरायुधस्तदा स्वाहा सम्मानितानाद्योच्चैः सट्टहासं मुहुर्मुहुः तस्य नादेन घोरेण कृष्णमापुरितं नभः स्वाहा ओमायतादिभातावृतिशब्दो महानभोच्चक्षुभुः सकलालोका समुद्राजा च गम्भीरे स्वाहा चचालवसुधा चैलो सकलाश्च मेदरः जयति देवश्मुदातमुचु सिंहवाहिनीं स्वाहा पुरमुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्टा समस्तं संक्षुब्धं त्रैलोक्यं ममरारयः स्वाहा सिन्नद्धा किल सैन्यस्ते समुत्तस्तुर्यायुधः अह किमिति क्रोधादा पश्य महिषासुरः स्वाहा अप्यधावततं शब्दामशेषैरासरेर्वृतः सा तदर्शा ततो देवीं व्याप्यलोकात्रयं त्विषा स्वाहा पादाग्रन्थनतभुवं किरीटो लिखिताम्बरां शोभिता शशपातालं धनुजानि स्वनेन तां स्वाहा दीशो भूजा सहस्रेण समस्ताद्यप्य संस्थितां तथा प्रभावृते युद्धं तया देव्या सुरद्विषां स्वाहा शस्त्रैर्बहुधा मुक्तैरादिपीतदिगन्तरं महिषासुरसेनानि जिह्युरख्यो मासुरः स्वाहा युधे दामरज्जान्ये तुरङ्गाबलान्वितः अर्थानामयुधे षड्भिरुदग्राख्यो महासुरः स्वाहा अयुध्येतयुतानां च सहस्रेण महामनुः 50 विष्णुयुतेरशीलो मामासुरः स्वाहा अयुतानां शते षड्भिर्वास्कुलो युधेरणे गजबाजी सहस्रोघेरणे गेह परिवारितः स्वाहा ऋतोरथानां कोटिया च युध्ये तस्मिन् युध्यत बिडालख्योयुतानां च 50 बिर्धायुतैः स्वाहा युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र दशोर्धनागहैर्विताः स्वाहा युधो संयुगे देव्या सह तत्र मासुरः कोटि सहस्रैस्तु रथानां दन्दितां ददा स्वाहा यानां च वृतो युद्धे तत्र पुण्मयिषासुरासो मेरेर्भिन्दिपाले च शक्तिभिर्मूषलेस्तथा स्वाहा युधो संयुगे देव्या खड्गे पशुपट्टिशैः केचित् चिक्षुपुष्यत्यै केचित् पाशतापरे स्वाहा देवीं खड्गाप्रहारे दूते तावन्दं वदक्रमोधापि देवी ततस्थाने शस्त्राण्यस्त्राणि चण्डिका
नीलाम्बिका स्वाहा नीललेव प्रचिच्छेद निजशस्त्रसवर्षिणी अनायस्नान देवी स्तूयमान सुक्षिभिः स्वाहा मोदासूरदेहेषु सत्राण्यस्त्राणि चेश्वरेषु विरुद्धो दिव्यावाहन केसरे स्वाहा चचारासुरसैन्येषु वनिष्वेव हुताशनः निःश्वासमुष्ययांश युद्धमानारणेऽम्बिका स्वाहा एव सद्या सम्भूता गणादातायुधस्ते परशुरभिर्भिन्निबालासिपट्टिशैः स्वाहा नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटान्गणां शङ्खास्तापरे स्वाहा सेवन्ये तस्मिन् युद्धामहोत्सवे ततो देवी त्रिशूलेनागतया शक्तिवृष्टिभिः स्वाहा खड्गादिभिः शतशो निजगान महासुरान् पातयामस चैवन्यान् घण्टास्वन विमोहितान् स्वाहा असुरान् भूपिपाशेन वधवाधान्यान् कर्षयत् केचिद्विदाकुटादिगणे खड्गपादेस्तथा परे स्वाहा विपोथितानि पातेन गदया भुविशेर देवे मुच्च केचिद्रुतमुसलेन वृषमदाः स्वाहा केचिन्निपतिता भूमो भिन्नाशूलेन वक्षसे निरन्तरासुरोगेण कुता केचिद्रिणाजिरे स्वाहा श्येनानुकन प्राणान् मूचुस्थितशर्दनः केशंचित् भवच्छिन्ना छिन्नग्रीवास्तापरे स्वाहा विरासे वेदुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्गात्परे वेदुरभ्यां महासुराः स्वाहा एकभावक्षरणा केचिद्दिवे व्याद्विदाकृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः स्वाहा कबन्धायुयुधुर्दिव्या गृहीता परमायुधाः निरुद्धापरे दत्तार्धेतुर्यालयाश्रिताः स्वाहा कबन्धाश्चिन्नशिरसः खड्गशक्तुष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः स्वाहा पातितेरसनाकाशवेरसुरे च वसुन्धरा गम्यसा भवद्द्रात्वाभुत्समहारणः स्वाहा शोणितौका महानद्य सद्यस्त्रवत्स्रुवो मध्ये च सुसैन्यस्य वारणासुरवाजिनां स्वाहा शनेन तन्महासन्यामसूराणां ददाम्यकारिण्येषयं ददावन्ये द्रोणदारू महाजयां स्वाहा सचसिंहो महानाद मृत्युजन्तुरकेशरः शरीरेभ्यो मदारेणामसूनीव विजिन्वते स्वाहा देव्या गणेशरे तत्राकृतं युद्धं महासुरैः तदेषां दूतुसुरदेवाः पुष्पवृष्टिमुदो दिवि ॐ स्वाहा शरणागत दीनार्दावरिद्राणापरायणे सर्वशार्दी हरे देवी नारायणी नमोस्तुते स्वाहा बोल श्री कुलदेवी मातने जय उद्याद भानुसहस्रकान्तिमुरणाघ्रोमां शिरो मालिकां रक्तालिप्तपयूधरां जपपटिं विद्याभवेतिं वराम् हस्ताब्जेन्द्रेन्द्रविलसद्वक्तारविन्दश्रियां देवीं बद्धहिमां सुरत्नमुकुटां वन्दे रवीन्दस्थिता आहुत्यब्दजा ॐ ह्रोषिर्वादः स्वाहा निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानि चक्षुरः गोपाद्यो युद्धुमदाम्बिकां स्वाहा स्वादेवीं सरवर्षेण ववर्षा समरे सुराय मेरुगिरे शृङ्गां दोयवर्षेण दोयदः स्वाहा तस्य चित्वा ततो देवी लीलयेव शरोत्करान् जगान् तुरगान् बाणे यन्तारं चैव वाजिनां स्वाहा चिच्छेदधनु सद्योध्वजं जाते समुत्थितं बिभ्याद देवगात्रेषु छिन्नधनवानमाशुकैः स्वाहा सचिन्नधनवा विरतो ताश्वोत सारथिः अभ्यधावतां देवीं खड्गचर्मधरोऽसुरः स्वाहा सिंहमाद्य खड्गेन तीक्ष्णधारेण मूर्धनीया जगानाभुजे सभ्ये देवीमप्यतिवेगवान् स्वाहा तस्या खड्गोभुजं प्राप्य वफालनरूपनन्दन ततो जग्रह शूलं स कोपादरुणलोचनः स्वाहा क्षेपाजातदद्धूपद्रकाल्यां महासुराजाद्बल्यमानं तेजोभिरभिबिम्बामिवाम्बरात् स्वाहा दृष्ट्वा तदा पदच्चूलं देवी शूलममुञ्चत तच्छूलं शतधानेत तीतं स च महासुरः स्वाहा तस्मिन् महावीर्ये महेशस्य जमुपदुवाजगामागजारूढ रामरद्रेतशार्दनः स्वाहा सोऽपि शक्तिममोचात देव्यास्तामम्बिकादुतं हुङ्कारभिहतां भूमो पातयामास निष्प्रभां स्वाहा भग्नां शक्तिं निपतितां दत्त्वा क्रोधासमन्वितः शिक्षेप रामरशूलां बाणे तदपि साक्षिणः स्वाहा तदा सिंहः समुत्पत्य गजगुम्बान्तरे स्थितः बाहो युद्धेन युधे तेनोच्चे स्त्रीदशारिणा स्वाहा युध्यमानो ततस्तो दूतसमानागां महिं गतो युधारेति संरब्धो प्रहारेरतिदारुणैः स्वाहा ततो वेगात् कमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरचामरस्य पृथक्कृतं स्वाहा उदग्रचारणे दिव्या शीला वृक्षादिभिर्हता दण्डमुट्टितले जेवा करालश्च निपातितः स्वाहा देवी क्रुद्धा गदापाते चूर्णयामास चोद्धतं वाष्कलं बिन्दिपालेन बाणे ताम्रदथान्तकं स्वाहा उग्रास्यामुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्राजा त्रिशूलेन जगाना परमेश्वरे स्वाहा विडालस्यासिनाकायात् पातयामास वैशिरः दुर्धरं दुर्मुखं जोभो शेरनिन्येयमक्षयं स्वाहा एवं सङ्घ्रियमाणे तु स्वसैन्यमैषासुरः मायिषेण स्वरूपेण त्रासयामास तान् गणान् स्वाहा काञ्चित्तुण्डप्रहारेण क्रोक्षेपे तथा प्राणलाङ्गुलिना ततश्चान्यान् शृङ्गाभ्यां च विदारितान् स्वाहा वेगेन काचित्परान्नादेन भ्रमणेन जारितवासपवनेनान्यान् बाधयामास भूतले स्वाहा निपात्य प्रमदानीकमभ्यधावत सोऽसुरः सिंहन्तुं महादेव्या कोपं चक्रितोऽम्बिका स्वाहा
स्वाहा सोऽपिकोपान् महावीर्याघूरक्षुण्णा महीतलः शृङ्गाभ्यां पर्वतानुज्जादिक्षेपजाननादजा स्वाहा वेगभ्रमण विक्षुण महितस्य व्यशीर्यत लाङ्गुलेन तश्चाप्ति प्लावयामास सर्वतः स्वाहा शृङ्गा विभिन्ना च खण्डं खण्डं युयुर्गणः श्वासानिलता सिद्धो निभेदुर्नभसोजलाः स्वाहा इति क्रोधो समात्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदा करोत् स्वाहा हित्वादस्य पेपाशं दम्बबन्धं महासुरां सत्याजामायुषं रूपं सौपिबद्धो महामृदे स्वाहा ततः सिंहः भवत् सद्यो यावत्स्यामम्बिका शिरः छिन्नति तावत् पुरुषः खड्गपाणिर्दृश्यत स्वाहा तत एवाशु पुरुषं देवी जिच्छेदशायकैहेदं खड्गाचर्मणाधार्तं तथा धूभुन्महागजः स्वाहा हरेण च महासिंहं तं च कर्ष जगच्च कर्षतस्तुं करं देवीं खड्गेन कुरुतं ततः स्वाहा ततो महासुरो भूयो मायुषं विपराजितदेव क्षोभयामासं त्रैलोक्यं सचराचरं स्वाहा तथा क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपो पुनः पुनश्चैव जहासारुणलोचना स्वाहा सा च तान् प्राहितांस्तेन चूर्णयन्ति श्रोत्कर्हे उवाच तं मदोदूत मुखो रागाकुलाक्षरं स्वाहा देव्युवाच स्वाहा गर्ज गर्ज क्षणमूढ मधु यावत् पिबामयं मया त्वयि तेव गर्जन्त्याशु देवताः स्वाहा रोषिर्वाच स्वाहा एवमुक्ता समुत्पत्य स्वाहा तं महासुरं पादेन क्रम्य कण्ठे च शूलेनेन मताडयत् स्वाहा दिव्यावीर्येण संवृतः स्वाहा निष्क्रान्त एवासो युध्यमानो महासुरः त्वया महासिनः देव्या शिरचित्वा निपातितः स्वाहा हा कृतं सर्वं नित्यधन्यं ननासदात्पर्शं जावरं जग्मो सकला देवतागणाः स्वाहा तुष्टुस्तां सुरा देवीं सह देव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नृतुश्चाप्सरो गणः ॐ स्वाहा शरणागत दीनार्दावरिद्राणापरायणे सर्वशार्दी हरे देवी नारायणे नमोस्तुते स्वाहा बोल श्री गुरुदेवी महादानी जय कालाभ्राभां गणाक्षीररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणां त्रिशिखमपि करे रुद्वहन्तीं त्रिनेत्रां सिंहास्कन्धाधिरूढां त्रिभुवनमखिलां तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिशप्रदां सेवितां सिद्धिकामैः ऋषिर्वाच स्वाहा शकरादयासुरगणानि हते दिविर्ये दशमिन्दुरात्मनि सुरारिबले च दिव्यातां दुष्टभूप्रणतं दशरोधरां श्रावाग्भे बृहर्षपुलकोद्गमचारुदेहा स्वाहा तत्मिदं जगदात्मशक्त्या निविशेष स्वाहा बोलो पश्चिमदेन सर्वत्पावन किलदेव महर्षि पूज्यां भक्तान् तस्मै ददातु शुभानि सानः स्वाहा यस्या प्रभावतलं भगवान् नन्दो ब्रह्मरचने भक्तमलं बलं जासा चण्डिकाखिल जगत्परिपालनाय नाशाय दासभवयस्य मतिं करोतु स्वाहा श्रीः स्वयं सुकृतनां भुवनेश्वर लक्ष्मीः बाबात्मनां कृतधियां हृदेश बुद्धिः श्रद्धा सदां कुलजनं प्रभवस्य लज्जातां त्वां तस्मै देवी विश्वं स्वाहा यं वर्णयामतमरूपमचिन्त्यमेतत् किं जातिवीर्यमसुरक्षयकारि भूरि किं जावेदृदानि तवद्भुतानि सर्वेषु दिव्यसुरदेवगणादिकेषु स्वाहा तु समस्त जगदां त्रिगुणावदोषेण नज्ञार्यसि हरिहरादिभिरप्यवारा सर्वाश्रयाखिलमिदं जगदं सबूतम् अव्याकृताहि परमा प्रकृति समाद्या स्वाहा यस्यादमद्दसुरदा समुदीर्णेन तप्तिं प्रयासकलेषु मुखेषु देवी स्वाहा दिवे विदुगणशुद्धे दुरुच्चारे सेतमदेव जने सुदादा स्वाहा या मुक्तिः दुर्विचिन्त्य महाव्रता त्वमभ्यस्य सुनियतेन्द्रिय तत्त्वसारैः मोक्षार्थिभिर्मुनिवरस्त समस्त दोषैर्विद्यास्ता भगवती परमाहि देवी स्वाहा शब्दात्मकासिमुलर्गदधां दानामद्गेधरम्य पदपाठपदां दधां नाम देवी त्रय भगवती भवपावनाय वार्ता सर्वजगदां परमाद्यन्त्रे स्वाहा दासी देवी दिताखिल सुतसारा दुर्गासी दुर्गे भवसागर नवरसंगा श्री कैटवारि हृदय कुमतादिवासा गौरी त्वं विशेषमौलिकृत प्रतिष्ठा स्वाहा ईषत्सासमूलं परिपूर्णचन्द्राबिम्बानुगारिगणगोत्तमकान्तिकान्तां मध्यद्भुतं बृहतमातरसां तथापि भक्तं विलोकदामैषासुरेण स्वाहा दृष्ट्वा देवी कृतं प्रकुटिकरालमुच्यङ्ग शाङ्गसदृश्छव्यन् सद्य प्राणान् मोमोचमैषस्तद्विचित्रं के जीव्यते कृतां तकदर्शनेन स्वाहा देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि गो भवति कुलानि विघ्नातमे देवदस्तमे तन्नीतं बलं सुफलं महिषासुरस्य स्वाहा सम्मता जनपदेषु धनानि तेषां तेषां येषां सेन च सीदति धर्मवर्गः धन्यास्तेव निवृत्तात्मजवृत्तिदारा तेषां सदभ्युदयदा भवति प्रसन्ना स्वाहा धर्म्याणि देवी सकलानि सदैव कर्मानित्याता प्रतिज्ञां सुकृते करोति स्वर्गप्रयासो भवति प्रसादालोकत्रेऽपि फलदाननुदेवी तेन स्वाहा स्मृतार्षभेदमशेषन्तो स्वस्थे स्मृतामतमदेव शुभं दासी दारिद्र्य दुःख व्याहरणं दन्या सर्वोपकारकरणाय सदा दिष्टा स्वाहा
स्वाहा देभिर्हते जगदपे सुखं ददेते कुर्वन्तु नाम नरकाय जराय भावं सङ्ग्रामवृद्धिमधिगम्य दिवं प्रयान्तो मतवेदिनो महितान्विनयन्ति देवी स्वाहा अष्टवैव कमिन भवति प्रकृति भस्मा सर्वान् सुरान् श्रेणेत् सुस्त्रं लोकान् प्रयान्तरूपो वैश्यसृद्धा इत्थं मत्रिभवति देशविदेति साध्वी स्वाहा वर्गप्रभानि करविस्फुरणे तदोग्रे शूलाग्रकान्तिने वहेन तदो सुराणां यन्नागता विलेमं समदिन्दुखण्डा योग्याननं तव विलोकयतां तदेदात् स्वाहा वृत्तवृत्तशमनं तव देवी शीलं रूपं तथैव तद्विचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तर तदेव पराक्रमाणां वैरिष्वपि प्रकटिते द्वैत्थं स्वाहा येनोपमा भवति देशे पराक्रमस्य रूपं च शत्रुभयकार्यति हारिकुद्राजित्ये कृपासमननिष्ठुराजदष्टाद्वय्येव देवरदे भवनत्रयेऽपि स्वाहा लोक्यमेतदखिलं रूपनाशनेन त्रातं तया समरमूर्धनि देवी अथवा नीता देवं प्रगणाभयमस्माकमुन्मदसुरारिभवं नमस्ते स्वाहा शूलेन पाहिनो देवी पाहि खड्गेन जम्बिके खण्डास्वनेन न पाहि जापज्जानि स्वनेन च स्वाहा ज्यां रक्षाप्रतिजां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तदेश्वरी स्वाहा सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि यात्यर्थघोराणि ते तथा भुवं स्वाहा शूलगदादीनि यानि चास्त्राणि दम्बिके करबल्लौ सङ्गिनी ते रक्षां रक्ष सर्वदा स्वाहा ऋषिर्वाद स्वाहा एवं सदा सूर्यदेवी कुसुमैर्नन्दनोद्भवी अर्चनां जगदां तत्रीर्था गन्धानुलैवनैः स्वाहा भक्त्या समते से दिव्य धूपे धूपिता ब्राह प्रसाद सुमुखे समद्दान् प्रणदान् सुरान् स्वाहा देव्युवाच स्वाहा द्रियतां द्रिजा सर्वे दशबद्धोऽभिवाञ्छितां स्वाहा देवा ऊचुः स्वाहा भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते स्वाहा यदेहमेकं शत्रुरस्माकं महिषासुरयदि चापि विरोधे यद्वयास्माकं महेश्वरी स्वाहा सम्पदा तन्नो इन्द्रियता परमापदायज्ञमर्यादवेरेपे त्वं तुष्यत्यामलानिने स्वाहा तस्य वित्यर्थिर्विभवे धन्दारादि सम्पदां वृद्धे तत्प्रसन्ना त्वं भविता सर्वदाम्बिके स्वाहा ऋषिर्वाद स्वाहा प्रसादिता देवे जगदोर्थे ददात्मना तथे युक्त्या भद्रकाली बभुवान्तरितान् रूपः स्वाहा इत्येतत्कथितम्बोपाधम्बुता साधा पुरा देवी देव शरीरेभ्यो जगत्रयैतेषिणे स्वाहा पुनश्च गौरीदेहात् समुद्बुधा यथा बोधबुधाय दुष्टदैत्यानां था शुम्भनिशुम्भयोः स्वाहा रक्षणाय च लोकानां देवानाम् उपकारणे तच्छृणुस्वामयाख्यातं यथावत् कथयामि देवीम् ॐ स्वाहा शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्ति हरिदेवी नारायणे नमोस्तुते स्वाहा ॐ ऐं स्वाहा ॐ ह्रीं स्वाहा ॐ क्लीं स्वाहा बोल श्री गुणदेवी माता की जय જેને ચા પીવો હોય ચા ને ઠંડુ પીવો હોય ઠંડુ આપી દેજો ભાઈ યજમાનો આ લોકોને શરબત ચા જે વ્યવસ્થા હોય આપો યજમાનોને ધીમે ધીમે ફટાફટ આપો चक्रोदुर्वाणि कर्म च ततो देवा विनिर्धुता भ्रष्टराज्या पराजितः स्वाहा तदाधिकारादिरादाभ्यां सर्वे निराकृताः मासराभ्यां तां देवी संस्मरन्त्या पराजितां स्वाहा अस्माकं वरोधतो यथा पत्सु स्मृता किलः भवतां नाशिष्यामि तक्षणात् परमापदः स्वाहा ओमिति कृत्वा पतिं देवा हिमवन्दां नगेश्वरं दग्मुस्तत्रो ततो देवीं विष्णुमायां प्रतुष्टुभो स्वाहा देवा ऊचुः स्वाहा नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणदास्पदां स्वाहा रुद्राय नमो नित्याय गौरीद्रद्रै नमो नमः ज्योत्स्नाय चेन्दरूपिण्यै सुखाय सतं नमः स्वाहा कल्याण्ये प्रणदां वृद्धे सिद्धे गुरमो नमो नमः नैरुद्धे बुभृतां लक्ष्मी शर्वाण्येते नमो नमः स्वाहा दुर्गाय दुर्गपाराय साराय सर्वकारिण्ये ख्यात्यै तदेव कृष्णाय धूम्राय सतं नमः स्वाहा सौम्यादिरुद्राय नतातस्यै नमो नमः नमादगत्प्रतिष्ठाय दिव्ये कृत्यै नमो नमः स्वाहा या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु चेतनत्य विधीयते नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा
स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै स्वाहा स्वाहा बोलो। नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु ततं तस्यै व्याप्यदिव्यै नमो नमः स्वाहा चितिरूपेण या कृष्णामेतद्व्याप्यास्थिता जगत् नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा स्तुतासुरे पूर्वमभेट्टतन्त्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सानाशुपहेतुरीश्वरी शुभानि भद्राण्यविहन्तु तावदा स्वाहा या साम्प्रतं चोद्धतदित्यदाभितेरस्माभिरिषा चतुरे नमस्यते या च स्मृता दक्षिणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः स्वाहा रोषिर्वादा स्वाहा एवं सवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्यायोतो ये जाह्नव्यानुपनन्दना स्वाहा सप्रवित्तान् सुरान् सुभ्रू भवद्वेदूयते त्रिकाचरणकोशा तत्सज्जातमद्भूता प्रविच्चिवा स्वाहा स्तोत्रममेतत् क्रियते शुम्भदित्ये निराकृतेः देवेः समते समरे निशुम्भेनोपराजितेः स्वाहा कोशा तत्सज्जा पर्वत्यानेषु तामिका कौशिकेति समस्तेषु ततो लोकेषु गीयते स्वाहा तस्यामि निर्गतायां तो कृष्णा उत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया स्वाहा परं रूपं विप्राणां सुमनोहरां ददर्श चण्डो
मुण्डज्जा भृत्यो शुम्भनिशुम्भयोः स्वाहा ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यस्त्री महाराज भासयन्ति हिमाचलं स्वाहा क्वचिद्रूपां दुष्टं केन उत्तमं ज्ञायतां गप्यसो देवी गृह्यतां दासुरेश्वरा स्वाहा श्रीरत्नमति चार्वङ्गी द्योतयन्ति दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति स्वाहा यानि रत्नानि मणियोगजस्वादीनि वै प्रभोते लोक्ये तु समस्तानि सम्प्रतं बान्धिते गृहे स्वाहा ऐरावत समानितो गजरत्नं पुरन्दरत् पारिजात तरुश्चायां तथैवोच्चैश्ववाहयः स्वाहा विमानामान् सदयुक्तामेततिष्ठति देङ्गणे रत्नभूता विहानीतां विदासीत् विद्युदोद्भुतां स्वाहा निधीरेश महापद्म समानितो धनेश्वरात् किञ्जल किनिं ददोचाब्धिर्मालामम्लान् पङ्कजां स्वाहा सत्वरं देवारुणं गेहे काञ्चनस्रावितिष्ठति यदा यञ्जनवरो यापुराश्रिप्रजापतेः स्वाहा क्रान्तिदो नाम तिरीश त्वया ऋता पाशसलिलराजस्य भातुस्तव परिग्रहे स्वाहा विशम्भश्चाभिजाता समद्दारत्नजातयः वह्निरपि ददूतुभ्यामग्निरोषे जवासधे स्वाहा एवं दैत्रेन्द्ररत्नानि समस्तान्यारुतानि ते श्रीरत्नमेषा कल्याणि त्वया कस्मान्न गुह्यते स्वाहा ऋषेरुवाच स्वाहा निशम्यतेव च शुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरं स्वाहा इति चेदीदवक्तव्यासागतभावजनान् मम यथा दभ्येति सम्पृद्ध्यादया कार्यं त्वया लघु स्वाहा तत्र गत्वा शेत्रात्रे शैलोदेशे दिशोपने सा देवी तां ततः प्राह लक्षणं मधुरया गिरा स्वाहा दूतवाद स्वाहा देवी दैत्येश्वर शुम्भ त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः स्वाहा अव्याहताग्न सर्वासु यदा देव योनिषो निर्जिताखिलदित्यारि स यदा शृणुस्वदत् स्वाहा मम त्रैलोक्यमखिलं मम देवावशानुगायज्ञभागनहं सर्वानुपश्नामि पृथक् पृथक् स्वाहा त्रैलोक्येवररत्नानि मम पश्यान् शेषतथैव गजरत्नं जारत्वात् देवेन्द्रवाहनं स्वाहा शिरोदमथनोद्भूतमश्वरत्नं ममामरेः उच्चैः संतग्न तत्प्रणिपत्य समर्पितं स्वाहा यानि जान्यानि देवेषु गन्धर्वेषु ऋगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्वाहा रत्नभूतान् त्वां देवी लोके मन्यामहे वयं सा त्वामस्मानुपागच्छ यतो रत्नभुजो वयं स्वाहा मां वाममानुजं वापेणुषं वामोरविक्रमं भजध्वं चञ्चलाभाङ्गे रत्नभूता शिवय्यतः स्वाहा परमेश्वर्यमधुलं प्राप्स्यते मत्परिग्रहते तद्बुद्ध्या समालोच्य मत्परिहृतां व्रज स्वाहा रोषेरुवाच स्वाहा इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगो दुर्गा भगवती भद्रायोदं दायते जगत् स्वाहा ॐ देव्युवाच स्वाहा सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोद्वितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तादृशः स्वाहा प्रतिज्ञातं विद्या तत्क्रियते कथां श्रूयताम् अल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा स्वाहा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति स्वाहा तदा गच्छतु शुम्भोऽत्रान् शुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु स्वाहा दूत उवाच स्वाहा अपरिपतासिमेव त्वं देवी ब्रूहि मम कृतः त्रैलोक्ये कापुमादित्येतकरे शुम्भनिशुम्भयोः स्वाहा अन्येषामपि दैत्यानां सर्वे देवा न वैयुते तिष्ठन्ति सम्मुखे देवी किं पुनस्ति त्वमेकिका स्वाहा इन्द्राद्यः सकला देवासस्तुर्येषां न संयुगे शुम्भादीनां कथं तेषां श्रीप्रियासाधितं मुखं स्वाहा सा त्वं गच्छ मयोक्तां पार्श्वं शुम्भनिशुम्भयोः केशाकर्ष विनिर्धृता गौरवमागमिष्यसि स्वाहा देव्युवाच स्वाहा एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स्वाहा त्वं गच्छामयुक्तं तेतदेतत् सर्वमाददा तदा दक्ष्वा सुरेन्द्राय सतयुक्तं करोतु ॐ स्वाहा शरणागतदीनार्दापरिद्राणापरायणे सर्वस्यादि हरे देवी नारायणी नमोऽस्तु ते स्वाहा बोल श्री कुलदेवी मादनी जय नागाधीश्वर विष्टरां भणिभणोदं धोरुराज्ञावलीं वास्वद्देहलतां दिवाकर्णिभां नेत्रत्रयोद्भासिताम् माला कुम्भकपाल नीरजकरां चन्द्रार्धचूडाम्बरां सर्वाग्नेश्वर भैरवाङ्गिलयां पद्मावतीं चिन्तये आहुत्याप्तजाऊं रोषिर्वाच स्वाहा इत्यागणमजो दिव्यां साधूर्तं वर्षपुरितां समाजष्टं समगम्य देतर विस्तर स्वाहा दस्य दूतस्य तद्भक्त्यामा कन्यासुरा तदा सक्रोधा प्राहदित्यानामधेवं धम्रलोचनां स्वाहा
त्वं सौजन्य परिवारितः तमानाय बला दृष्ट्वा केशाकर्षण विफलां स्वाहा तत्परित्राणदागजयति देवो तिष्ठते पराधान्तव्यो मरो वापि यक्षो गन्धर्वेव वा स्वाहा ऋषिरुवाच स्वाहा श्रीनाग्रप्राताधिकरं श्रीधादिद्यो धूम्रलोचनावृतारत्यासहस्राणां सुराणां दुर्लभ्ययो स्वाहा स दृष्ट्वा तां ततो देवीं तुहीना जलसंसितां जगादोच्चे प्रियाहीति मूलं शुम्भनिशुम्भयोः स्वाहा वृद्ध्यादवोदे मद्वर्धारमुपेक्षते ततो बलान्नयाम्येष केशाकर्षणविफलां स्वाहा देव्युवाच स्वाहा दैत्येश्वरेण परितो बलवान् बलसमृद्धः बलान्नयसि मामेवां तथा किं ते करोम्यहं स्वाहा ऋषिरुवाच स्वाहा इत्युक्तो सोऽप्यतावत्तावसरो धूम्रलोचनाङ्कारेणेव तं भस्मा सा चकाराम्बिका ततः स्वाहा तथा क्रुद्धं महासैन्यमसुराणां तथाम्बिका वोषसायके तीक्ष्णे तथा शक्ति परस्वदैः स्वाहा ततो धूता सदा गोपात्कृत्वानादं सुभैरवं पपातासूरसेनायां सिंहो दिव्याः स्ववाहनः स्वाहा काञ्चित् करप्रहारेण दैत्यन्यासेन च परन्नाक्रम्य च धरणिनान्यान् स जगान महासुरान् स्वाहा केशादित्पार्यामासानखे कोट्टानि केसरीधातलप्रहारेण शिराजीकृतवान् पृथक् स्वाहा विच्छिन्न बाहु शिरस कृतास्तेन तथा परे पपोच रुधिरं कोष्ठादन्येषां दुतकेसरः स्वाहा क्षणेन तद्बलं सर्वं क्षयं नीदं महात्मना तेन केसरिणा दिव्यावाहनेनादिगोपिना स्वाहा सुरं देव्या निहन्तं धूम्रलोचनं बलं च क्षयितं कृष्णं देवी केसरिणा ततः स्वाहा गोपदित्याधिपति शुम्भावृत्पुरिदादरः ज्ञापयामासद्रो चण्डमुण्डो महासुरो स्वाहा हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितो तत्र गच्छात गत्वा च सा समान्यतां लघु स्वाहा केशेर्वाकृषिपदभावाय दीपो दण्डयो युधे दाशेषार्धे सर्वैर्विनिहन्यतां स्वाहा तस्य मतायां दुष्टायां सिंहे च विनिपादिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा दामधाम्बिकाम् ॐ स्वाहा शरणागतदीनार्दापरित्राणापरायणे सर्वजाति हरे देवी नारायणी नमोस्तुते स्वाहा बोल श्री कुलदेवी मादनी ध्यायेय्यां रत्नपीठे शुककलपठितां शृण्वतीं श्यामलाङ्गीं न्यस्ते काङ्ग्रीं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्लहाराबद्धमाला निमितविससाच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिबालाम् ॐ रोषिर्वाजा स्वाहा आग्नप्तस्थितो दित्य चण्डमुण्ड पुरोगमः चतुरङ्गो परोपेतायुरुभ्युददायुधः स्वाहा दुद्रुसुते ततो देवी मीषद्दासां निवसितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने स्वाहा तेन दृष्ट्वा तं समादाद्यो मुदीयं चक्रुदित्याः आकृष्टायावसिता तत्स्यान्ये तत्समीपकाः स्वाहा ॐ तथा कोपं चकारोच्चैरम्बिका दानरेन्द्रे गोपेन दासावदनं वशीवर्णमभुत्तदा स्वाहा कोटिकोटिलत्तस्याल्लाटफलकद्रुतं काली करालवदना विनिष्क्रान्ता शिपाशिनी स्वाहा विचित्रा खडवाङ्गरा नरमाला विभूषणाद् विभेधर्मा परिधानात् गमाधादिभैरवा स्वाहा विस्तरवदना जिह्वाल्नभीषणा निगमना रक्तनयना नादापुरितदिग्मुखा स्वाहा सापेकीनाभिपतिता घातयन्ति महासुरान्यन्ये तत्र सुरारिणामभक्षय तदद्बलं स्वाहा पार्श्वग्राहं वृषग्राही योधघण्टा समन्वितान् समादाय हस्ते नमके चिक्षेपवारणान् स्वाहा योधं दुर्गेऽर्थं सारथिनाथानक्षेभ्य दक्षिणे दर्वयन्ति भैरवां स्वाहा एकं चक्रः केशेषु ग्रीवाय मथचापरं पादेन क्रमचैवान्यमुरसंयमोथयत् स्वाहा तेनोक्तानि छात्राणि महात्राणि दासुरेः मुखेन दगराश्रावधेर्मथितान्यभिः स्वाहा बलीनां तद्बलं सर्वमसुराणां दुरात्ममर्दभक्षश्चान्यन्यप्यचार्य तथा स्वाहा वसीनानि हदा केजी हडवाङ्गदारिदादिग्विनाथं सुरादन्दाग्राभि हदास्तदा स्वाहा शनेन तद्बलं सर्वमसुराणां निबद्धं दृष्ट्वा चण्डविद्राव तां कलिमतिभीषणां स्वाहा सर्वर्षिर्महाभीमेर्भीमाक्षितां महासराधादयामादग्रेजामुण्डः क्षिप्तः सहस्रजः स्वाहा तानि चक्राणि नेकानि विषमानानि तन्मुखं बभुर्यथर्बिम्बानि सुबोहोनि गणोदरं स्वाहा सातिरुषा भीमं भैरवनादिने काली करालवक्रान्ता दुर्दर्शा दशनोज्ज्वला स्वाहा उत्थाय च महासिंहं देवी चण्डवधावत गृहीत्वा च केशेषु शिरस्तेन सिनाचिनत् स्वाहा मण्डोऽप्यधावत्तां नृत्वा चण्डं निपातितां तामप्यपातयद्भूपो सा खड्गाभिहतं मृषा स्वाहा शेषं ततः सैन्य दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजेभयादुरं स्वाहा दण्डजगाले च गृहीत्वा मण्डमेव च प्राह वृदण्डः सा मिश्रामभ्येत्य
चण्डिकां स्वाहा मया तवात्रोपरुतौ चण्डमुण्डो महापशो युद्धेग्नेशं शुम्भं निशुम्भं च निस्यसि स्वाहा ॐ रोषिर्वाद स्वाहा तावादितो तद्दृष्ट्वा चण्डमुण्डो महासुरो वाचकालिं कल्याणीं तं चण्डिकावचः स्वाहा यस्माद्दण्डं च मुण्डं च गृहीत्वा समवागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ॐ स्वाहा शरणागत दीनार्दा परित्राणा परायणे सर्वजाति हरे देवी नारायणे नमोस्तुते स्वाहा बोल चामुण्डा मातनी अरुणां करुणातरङ्गितक्षें गुदपाशाङ्कुशबाणजापहस्तां मणिमादिभिरावृता मयूखेरहमित्येव विभावये भवानी आहुतिअप्तजा ॐ रोषिर्वाद स्वाहा चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु सहितेष्वसुरेश्वरः स्वाहा तदकोपापराधीनादेदाशुम्भप्रतापवाद्योगं सर्वसैन्यानां नित्यानामतिदेशः स्वाहा अद्य सर्वबलैर्दैत्या षडाशीतिरुदायुधः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैरुतः स्वाहा कोटिवीर्याणि पञ्चाशत् शूराणां कुलानि वेशतं कुलानि धूम्राणां निर्गच्छन्तो ममाग्नया स्वाहा कालकादोरदा मौर्या कालके अथतासुरः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम स्वाहा इत्याज्ञाभ्यासुरपतिः शुम्भो मेनवधासनां निर्जगामा महासैन्या सहस्रैर्बहुभिर्वृतः स्वाहा आयन्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वने पूरयामास धरणी गगनान्तरां स्वाहा सिंहो महानादामतीवाग्रूतभाण्डुपा दन्नादामम्बिकारूपब्रह्मयः स्वाहा धनुर्जासिमघण्टानां नादावुरदिङ्मुखा निर्दर्भिषणे काले जिज्ञे विस्तारितानना स्वाहा तां निनादामुपाश्रुत्यादित्यसैन्ये चतुर्दिशां देवी सिंहस्तथा काली शरौषे परिवारिताः स्वाहा एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवाय अमरसिंहानावती वीर्यबलान्वितः स्वाहा ब्रह्मेशा गुह विष्णूनां तथेन्द्रस्य च शक्तया शरीरेभ्यो विनिष्क्रम्य तद्रूपे चण्डिकां योः स्वाहा यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्चक्तेरसुरान्योद्धुमाययो स्वाहा युक्ता विमानाग्रे धक्षरुद्राकमण्डलुवायाधा ब्रह्मणा शक्तिर्ब्रह्माणि सा विधीयते स्वाहा माहेश्वरी वृषारूढा त्रिशूलवरधारिणी माहिवलया प्राप्ता चन्द्ररेखा विभूषणा स्वाहा कौमारी शक्तिहस्ताजा मयूरावरवाहना युध्यमभ्याययो दिद्यानम्बिका गोहरूपिणी स्वाहा तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्ख चक्र गदा शारङ्ग खड्गहस्ताभ्युपाययो स्वाहा यज्ञवाराहमतुलां रूपं या विप्रधूहरे शक्तिधाभ्यायो तत्र वाराहिं बिभ्रतीतनों नारसिंहिं नृसिंहस्य बिभ्रति सन्दृशं वपुः प्राप्ता तत्र तथाक्षेप क्षिप्तनक्षत्रिसंहतिः स्वाहा वज्रहस्ते तथैवेन्द्रियगजराजो परिस्थिता प्राप्ता सहस्रनयना यथा चक्रतथैव तथा परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यतामसुरा शीघ्रं मम प्रीत्याह चण्डिकां स्वाहा ततो देवी शरीराद्यो विनिष्क्रान्तादिभीषणा चण्डिका शक्तिरत्युग्रा शिवासादा निनादिनी सा चाह धूम्रजटिलमीशानाम पराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयोः स्वाहा रोहे शुम्भं निशुम्भं जादानवावति गर्भितो ये जान्ये दानवा तत्र युद्धाय समुपस्थिताः स्वाहा त्रैलोक्यमिन्द्रो लभतां देवा सन्तो हविर्भुजः युं प्रयात पातालमधिजीवितुमिच्छता स्वाहा बलावले पादसज्जेत् भवन्तो युद्धकाङ्क्षिणा तदा गच्छतुरुप्यन्तो मच्छिभावितेन वः स्वाहा यतो नियुक्तो दोत्येन तया देव्या शिव स्वयं शिवदोतेति लोकेऽस्मिन् ततो ख्यातातिमागता स्वाहा देवी श्रुत्वावतो दिव्या सर्वाख्याता महासुराः मूर्धा पूरिता जग्मो यत्र कात्यायनि स्थिता स्वाहा तथा प्रथममेवाग्रे शरशक्त्युष्टिवृष्टिभिः भवशुरुद्धतां वर्षास्तां देवी ममरारयः स्वाहा साधदान् प्रहितान् बाणान् झूलशक्ति परस्वतान् जिच्छेदालिलियात्माता धनुर्मुक्तिर्महेषुभिः स्वाहा तस्यागतस्तथा काले शूलपाता विदारितान् खटवाङ्गपोतितंश्चारिन् कुर्वती विचरत्तदा स्वाहा कमण्डलो जलाक्षेप हतवीर्यान् हतो तथा ब्रह्माणि जागरो शत्रून्येन येन स्मदावते स्वाहा माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जगान कौमारी तथा शक्यादिकोपना स्वाहा ऐन्द्रिये कुलिशपातेन सततो दैत्यदानवाः वेदुर्विदारिता पृथिव्यार्धिरौघप्रवर्षिणः स्वाहा कुण्डप्रहार विध्वस्ता दंष्ट्राग्रशतवक्षसः वारः मृत्युं न्यपतं चक्रेण च विदारितः स्वाहा नखैर्विदारिता जान्यान् वक्षयन्ति महासुरान् नारसिंही जटाराजो नादापुरणादिगम्बरात् स्वाहा सेरसुरा शिवदूत्यो विदूषितः पेतु पृथिव्यां पतितं च खादाथ सा तदा
स्वाहा विधिमद्रोगणं कृतं मर्दयन्तं महासनान् दृष्ट्वा विभावेने विविधेर्नेषु देवारिसैनिकाः पलायन् परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्यायो क्रुद्धो रक्तबीजो महासुरः स्वाहा रक्तबिन्दुर्यदा भूमो पततस्य शरीरदा समुत्पतति मेदिन्यात् प्रमाणस्तदासुरः एकदा पाणिरिन्द्रशक्त्या महासुर ततश्चेन्द्रियसौर्येण रक्तबीजमताडयत् स्वाहा कुलीशीनाहतस्यासु पौषुजराभूषोणितं समुत्तस्तुस्तुतो योधा शत्रुबाधत् पराक्रमाः यावन्ते पतिता तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जाता सद्वीर्यबलविक्रमः स्वाहा तेजापि युधस्तत्रा पुरुषा रक्तसम्भवाः समं मद्रुभिरद्युग्र शत्रुबाधादिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो योदाववाह रक्तं पुरुषा ततो जाता सहस्रशः स्वाहा वैष्णवी समरे जैनं चक्रेणापि जगानः गतया दाडयामास इन्द्रियतमसुरेश्वरम् वैष्णवे चक्रभिन्नस्य रुद्रस्रावसम्भवेः सहस्रशो जगद्व्याप्तं तत्प्रमाणेन महासुरैः स्वाहा शक्त्या जगानकुमारी वाराही जातदासि नामाहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् चापे गदया दैत्य सर्वयवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः स्वाहा तस्याः तस्य बहुधा शक्तिशूलादिभिर्भवे पुपादो यो वे रक्तो गातेन सच्छतसोऽसुराः स्वाहा तेश्चासुरा सुखसम्भूते रसूरे सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमं स्वाहा चण्डिकाभ्रासतवरावादिकालीं चामुण्डे विस्तीर्णं वदनं कुरु स्वाहा वक्षस्रपातसम्भूतान् रक्तबिन्दुन् महासुरान् रक्तबिन्दो प्रतिच्छत्वं वक्तृणानेन वेगिना स्वाहा भक्षयन्ति चरुडने तदुत्पन्नान् महासुरा एवमेष क्षयं देद्य क्षीणरक्तो गमिष्यते स्वाहा भक्ष्यमाणा स्वया चोगरा न चोत्पच्यन्ति जापरे इत्युक्त्वा तां ततो देवी शूलिनेन तं स्वाहा रघुमुखेन कालचक्रुहे रक्तबीजस्य शोणितां ततो सावाजगाना सागरया तत्र चण्डिकां स्वाहा चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्या तस्य देहात् बहुशुस्रावशोणितं स्वाहा यतास्ततस्तद्भक्त्रेण चामुण्डा सम्प्रसिद्धते मुखे समुत्कता यस्या रक्तपादान् महासुराः स्वाहा तां च खादाथ चामुण्डा पपोतस्य च शोणितं देवी शूलेन वज्रेण बाणैरस्फीरदृष्टिभिः स्वाहा जगार रक्तबीजं तं चामुण्डाभिः शोणितां स पपादामहे वृद्धे शत्रुसङ्घासमार्दः स्वाहा तक्ष महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशान् रूपा स्वाहा तेषां मातृगणो जातो ननर्दाढं मदद्दः ॐ स्वाहा शरणागत दीनार्दापरित्राणापरायणे सर्वशार्दी हरे देवी नारायणे नमोस्तुते स्वाहा बोल श्री कुलदेवी माता की जय बंधूक कांचन निभां रुचिराक्षमालां पाशाङ्कुशोजवरदां निजबाहुदण्डेः प्राणबिन्दुशकलाभरणं त्रिनेत्रामर्दमाम्बिके शमनिशं वपुराश्रयामि ॐ राजोवाच स्वाहा विचित्रमिदमाख्यातं भगवन् भवता मम देव्या च नित्यमात्म्यं रक्तबीजवदाशतं स्वाहा भूयच्छिद्याम्यहं श्रोतुं रक्तबीजे निपातिते जकारं वो यत्कर्म शुम्भस्यादिगोपनः स्वाहा ऋषिरुवाच स्वाहा गोपमतुलं रक्तबीजे निपातिते शुम्भासुरोन् शुम्भश्च हतेषु च हवे स्वाहा अन्यमान्यं महासैन्य विलोक्यामशमोद्वहन् अभ्यधावन्निति शुम्भथ मुखिया सुरसेनया स्वाहा तस्याग्रहतस्तथा पृथ्वे पक्वयोज्जा महासुरा सन्दष्टोष्टापुटः क्रुद्धा हन्तुं देवीमुपाययोः स्वाहा राजगाम महाविद्य शुम्भोऽपि स्वबलवृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं त्रिमातृभिः स्वाहा ततो युद्धामतीवासी दिव्या शुम्भनि शुम्भयोः शरवर्षामतीवो ग्रामेघयो एव वर्षतोः स्वाहा चिच्छेदस्तं सरं सब्जं चण्डिका स्वशरोत्क्रहे ताडयामास चाङ्गेषु शस्त्रोगे रसुरेश्वरो स्वाहा ॐ निशुम्भो निशितं खड्गः जन्मजाताय सुप्रभमतार्यमूर्धे सिंहं दिव्यावाहनमुत्तमं स्वाहा ताडिते वाहने देवीश्वर प्रेरणासिमुत्तमं निशुम्भस्य शुचिच्छेद चरं चाप्यश्च चन्द्रकं स्वाहा पिण्डे चर्मणि खड्गे च शक्तिं दिक्षेप सोऽसुरादामप्यस्य द्विजा चक्रे चक्रेणाभिमुखागतां स्वाहा गोपात्मान् रोधो शुम्भथ शूलं जग्राहदान
दानवः आयतं मुष्टिपातेन देवी तच्चाप्यचोणयत् स्वाहा विद्यासागतां सोऽपि चण्डेवाचण्डिकामते सापि दिव्यातिशूलेन भिन्ना भस्मत्वमागता स्वाहा तथा परशुहस्तं तमायतं दैत्यपुङ्गवम् आहत्य देवी बाणोकेरपातायत भूतले स्वाहा तस्मिन् निपतिते भूमो शम्भवीतविक्रमे भ्रातर्यतीव संक्रुद्धा प्रययो हन्तमम्बिकां स्वाहा सरतच्चुट्ये गृहीत परमायुधे भुजैरष्टाभिरुतर्वप्याशेषं भवो नमः स्वाहा समायान्तं समालोक्य देवी सङ्गमवादि अज्जा शब्दं जापितनुषाचकारातीव दूसहं स्वाहा पुर्यामासकपोनिजघण्टा स्वाहा बोलो। समस्तनित्यरे सेन्यानां तेजोवद विदायिनः स्वाहा तथा सिंहो महानाद्ये जाविदेजा महामतेः पूर्यामासकनं गां देवादिशोदशा स्वाहा तदा काले समुत्पत्ति अग्नं श्मामताड्यत्काराभ्यं तन्नादेन प्रक्षुणास्तेतरोद्दिताः स्वाहा अट्टाटः समदिवं शिवदूते जकारः देशब्देर्सुराश्रे चोषुम्बगोवाम्बरं ययो स्वाहा दूरात्मं दशिष्ठेति व्याजारम्बिका यदा तदा जयति भीतं देवी राक्षसंस्थैः स्वाहा सोम्बेनागत्या शक्ते मुक्ता जालादिभीषणायान्ति वह्निकूटावासारिदस्ता बहुल्कया स्वाहा सीमानादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनि स्वनि घोरो जिन्दवादवनिपदे स्वाहा सोम्बभुक्ताञ्जरान् देवी शुम्भद्वेदाञ्जरान् चेद स्वासरे रुग्रे सतरोधाद्रजः स्वाहा तथा सा चण्डिका क्रुद्धा शूलेन अभिजगानतं सदाभियतो भूमौ मूर्छितो निपपातः स्वाहा ततो शम्भो सम्प्राप्य चेतनामात्यकर्मुकाचकाना शरीरदेवीं कालीं केसरिणं ददा स्वाहा पुनश्च कृत्वा बहुनामयुतं मृदुजेश्वर चक्रायुधेन दिशच्छादयामास चण्डिकां स्वाहा ततो भगवती क्रुद्धा दुर्गा दुर्गार्जुनाशने चिच्छेदजाञ्जकराणे स्वासरे धायकाच्युतान् स्वाहा ततो निशुम्भो वेदेन गदामादय चण्डिकाम् अभ्यतावतवे हन्तुं दैत्यसेना समावृतः स्वाहा तस्यापतदेवासुगदां चिच्छेद चण्डिका खड्गेन शीतधारेण शतशूलं समाददे स्वाहा शूलहस्तं समायन्तं निशुम्भं रार्दनं हृदि विव्याधशूलेन वेगविद्येन चण्डिका स्वाहा भिन्नस्यादस्य शूलेन हृदयानि सुतोपर महाबलो महावीर्य तिष्ठेति पुरुषोपदान् स्वाहा तस्य निष्क्रामतो देवी परस्य स्वनवत्ततः शिरशिच्छेद खड्गेन तौ सावत्वद्भुवे स्वाहा तदा सिंहश्चकादुग्राजुण्डाषण्डो शिरोधरान् सुराता काली शिवदूते तथा परान् स्वाहा कौमारशक्तिर्निर्भिन्नः किञ्चिन्नेश्वरमासुरः ब्रह्मणि मन्त्रभूते दहन्तो येन निराकृतः स्वाहा माहेश्वरे त्रिशूलेन विन्नापेतो तथा परे वाराहितुण्डकातेन केचिज्जुर्णे कृता भुवे स्वाहा खण्डं खण्डं चक्रेण वैष्णव्यादानवाकृतः वज्रेण चन्द्रस्ताग्र विमुक्तेन तथा परे स्वाहा केचिद्दिने सुरसुराः केचिन्नष्टा महाहवात् भक्षिता च परे काली शिवदूते मृगादिभिः ॐ स्वाहा शरणागतदीनार्दावरिद्राणा परायणे सर्वस्यार्ति हरे देवी नारायणे नमोस्तुते स्वाहा बोल श्री कुलदेवी मात की जय। उत्तप्त हेमरुद्रां रविचन्द्रवह्निं नेत्रान्दनुशरयुताङ्कुशपाशशूलां मेर्भुजे सततीं शिवशक्तिरूपां कामेश्वरीं हृदिभुजामि धृतेन्दुलेखा ॐ रोषिर्वाज स्वाहा शुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं मन्यमानं बलं चैव शुम्भक्रोधो भविद्वचा स्वाहा बलाबले बादुष्टेत्वं वा दुर्गे गर्भमावन्यथामलमाश्रित्य युद्धिसे यातिमानिने स्वाहा देव्युवाच स्वाहा एके वाहं जगज्जद्राद्रिया कामापरावचता दृष्टिमय्येवाभिषन्ध्यो मध्यभूतयः स्वाहा समस्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्या तनो जग्मुरेके वासि तदाम्बिका स्वाहा देव्युवाच स्वाहा भूत्या बहुवीर्य रूप्ये दिता स्थिता तथा समृतमयकेव तिष्ठाम्या ज्योतिरो भव स्वाहा रोषिर्वाच स्वाहा तथा प्रवारुते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं स्वाहा सर्वर्षे सदा चित्रे धात्रे देवदारुणे हिन्द्रियोर्युद्धमुद्भूय सर्वलोकाभयङ्करं स्वाहा दिव्यान्यस्त्राणि शतसो मुमुचे अन्यथाम्बिका वभञ्जतानि दैत्येन्द्र सत्प्रतिघातकर्तुभिः स्वाहा मुक्तानि जैन दात्राणि दिव्यानि परमेश्वरी पपञ्चालेलीयवग्राहुङ्कारोच्चारणादिभिः स्वाहा सरस्वती देवी माचादयत सोऽसुरः सापि तत्कुपिता देवी धनुषिच्छेदचेषुभिः स्वाहा धनुषिच्छेद्याशक्तिमथाद्रेच्छेद्देवचक्रेण रामभ्यस्य स्थितां स्वाहा खड्गमुपादाय शताचन्द्रं च भानुमतोऽभ्यधावत्तदा देवीं दैत्या नाम दीपेश्वरः स्वाहा तस्यापतदेवासु खड्गं जिच्छेत् चण्डिका धनुर्मुक्ते शिते बाणे धर्मचार्गाकरामलं स्वाहा स्वतदादित्य छिन्नधन्वा विसारति जग्रहमुद्ग्रं घोरमम्बिका नितनोद्यतः स्वाहा चिच्छेदापतस्यापद्गरं शिते शरैः तापि सोदावद्दा मुष्टिमध्यमवेगवान् स्वाहा स मुष्टिं पातयामास हृदयदित्यपुङ्गभः देव्यास्तं चापि सा देवी तेलौणेन सताडयत् स्वाहा प्रहाराविहतो निपपादा महीतले स दैत्यराजा सा पुनरे
देवादधोत्तिरः स्वाहा उत्पत्त्या च प्रकुर्यच्च देवीं गगनमास्थितः तत्रापि स निराधाराय उदेतेन चण्डिका स्वाहा युद्धं खेतरादित्याचण्डिकाजा परस्परं चक्रुधु प्रथमं सिद्धामणि विस्मयकारकं स्वाहा युद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले स्वाहा साक्षिप्तोदरणिं प्राप्यामुष्टिमुद्यमवेगिताभ्यधावतदुष्टात्मा चण्डिकानिर्निच्छया स्वाहा समायन्तं ततो देवी सर्वदैत्य जनेश्वरं जगत्यं पातयामास भित्वा शूलेन वक्षसि स्वाहा स्वागता सूपपादोर्व्यां देवी शूलाग्रवीक्षता जालयं सकलां वृद्धिं सप्तदीपां समर्पदां स्वाहा प्रसन्नमखिलं हते तस्मिन् दुरात्मने जगत्स्वास्थ्य मतिवाप निर्मलं च भवन्नभः स्वाहा उत्पाद मेघासोल्काये प्रागासन्ते समं योषितो मार्गवाहिन्याद्दासन्दत्तपादिते स्वाहा ततो देवगणा सर्वे हर्षनिर्भरमानसा बुभुर्व निहते तस्मिन् गन्धर्वाल्तं जगुः स्वाहा अवाद्यध्वयवन्यसाप्सरोगणः वो पुण्यस्तुतावादः सुप्रभो बुद्धिवाकरः स्वाहा चोलोश्चाग्नय शान्ता शान्तादिग्जनितस्वनः ॐ स्वाहा शरणागत दीनार्दा परित्राणा परायणे सर्वशार्ति हरे देवी नारायणे नमोस्तुते स्वाहा बोल श्री कुलदेवी माता की ओम बालराविद्युतिमेन्दु किरीटां तुंगकुचां नयनाद्राययुक्तां वरदां कुशपाशां भीतिकरा प्रभजे भुवनेशे भीतिकरा प्रभजे भुवनेशे बोल कुलदेवी महादानी जय आहुति अपूम रोशिर्वाद स्वाहा सुरेंद्रे सेन्द्रासुरावनि पुरोगमास्तां कात्यायनं तुष्टवरिष्ठलाभाद् विकाशिदाशः स्वाहा ओम देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगदोखिलस्य प्रसीद विश्वेश्वरि भाई विश्वं दमेश्वरी देवी चराचरस्य स्वाहा आधारभूता जब स्वमेका मयि स्वरूपेण दस्यतासि अपं स्वरूपस्ताद्वय तद्व्याप्यते कृष्णमलङ्गविद्ये स्वाहा वां वैष्णवी शक्तिरन्द विर्या विश्वस्य वेदां परिमाधिमाया सम्मोहितं देवी समर्थमे तत्त्वं मे प्रसन्ना भूय मुक्ति हेतुः स्वाहा विद्या समस्ता स्तव देवी भेदाः स्त्रियः समस्ता जगत्सुद्वयेकया वृतमं वये तत्काते स्तुतिस्तव्य परावरोक्तिः स्वाहा सर्वभूताय दा देवी स्वर्गमुक्ति प्रदायिनी त्वं स्तुता स्तुतैका वा भवन्तु परमोक्तयः स्वाहा सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदेवी नारायणी नमोस्तुते स्वाहा कलाकाष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्योपरतो शक्ते नारायणी नमोस्तुते स्वाहा सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते स्वाहा सृष्टिस्थिति विनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणे नमोस्तुते स्वाहा शरणागत दीनार्थ परित्राण परायणे सर्वसार्थी हरे देवी नारायणी नमोस्तुते स्वाहा हंसयुक्ता विमानस्थे ब्रह्माणि रूपधारिणे गौषाम्बहक्षरिके देवी नारायणे नमोस्तुते स्वाहा त्रिशूलचन्द्रैधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते स्वाहा मयूरा कुक्कुटावृत्ते महाशक्तिधरे नगे कौमारी रूप संस्थाने नारायणे नमोस्तुते स्वाहा शङ्खचक्र गदाशारं गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते स्वाहा गृहीतोग्रा महाचक्रे दट्टोदूत वसुन्धरे वराहरूपिणी शिवे नारायणे नमोस्तुते स्वाहा नृसिंहरूपिणोग्रेण हन्त्युन्त्यत्यन्त कृतोत्तमे ते लोक्यत्राणसहिते नारायणी नमोस्तुते स्वाहा किरीटिनी महाभद्रे सहस्रानयनोज्ज्वले वृद्धप्राण हरे जयेन्द्री नारायणी नमोस्तुते स्वाहा शिवदूती स्वरूपेण अतदित्य महाबले घोररूपे महारावे नारायणी नमोस्तुते स्वाहा सहस्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणी नमोस्तुते स्वाहा लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते स्वाहा मेधे सरस्वती वरे भूतिभा प्रवितामसे नियते त्वां प्रसीदेशे नारायणी नमोस्तुते स्वाहा सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते वयभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते स्वाहा एतत्ते वदनं सौम्यं लोचनत्रयभूषितं वातना सर्वभीतिभ्यः कात्यायनी नमोस्तुते स्वाहा
ज्वालाकलारमत्युग्रमशेषासुरसोदनं त्रिशूलं भीतेर्भद्रकाले नमोस्तुते स्वाहा ीनस्ते दैत्यतेजाधीश्वरेणापुर्यया जगत्सा खण्डा पातु नो देवी पापेभ्यो न सुतानि वा स्वाहा असुरासुरमुसा पङ्कचर्चिस्ते करोज्वरः शुभाय खड्गो भवतु चण्डिके त्वं नता वयं स्वाहा रोगानशेषान् अपहन्ति दुष्टा रुष्टादु कामान् सकलानभिष्टान् वामाश्रितायां न विपण्डराणां वामाश्रिताय श्रयदां प्रयान्ते स्वाहा एतत् कृतं यत् कथं त्वयादिय धर्मदेशां देवी महासुराणां रूपेण नेकरबोधत्वमूर्तिं कृत्वा मिगे तत्र करोति स्वाहा विद्यासु रात्रेषु विवेकदीपेषु वाद्येषु वाक्येषु तुकातदन्यामवत्वकर्तेति महान्धकारे विभ्रामयत्येतदेव विश्वां स्वाहा रक्षांसि यत्रोग्रविशाश्च नागा यत्र रयोदस्य बुलानि यत्र दावानलो यत्र दाप्तिमत्ये तस्दा त्वं परिभासि विश्वं स्वाहा विश्वेश्वरि त्वां परिभासि विश्वं विश्वात्मिका धायवसेति विश्वं विश्वेशवन्या भवते भवन्ते विश्वाश्रयाये द्वय भक्तिनम्राः स्वाहा देवी प्रसिद्धि परिपालयनो रिबीदे नित्यं यथा सर्वदा तदेव सद्यः वापानि सर्वजगतां प्रशमं नयान्षु उत्पातपाक्षितांश महोपसर्गान् स्वाहा प्रणदानां प्रसिद्धत्वं देवी विश्वार्धारिणी त्रैलोक्यवासिनामिड्ये लोकानां वरदा भव स्वाहा देव्युवाच स्वाहा वरदाहं सुरगणावरं यन्मनसिच्छदातं ऋणुद्वं प्रयच्छामि जगतामुपकारकं स्वाहा देवाऊचुः स्वाहा सर्वा बाधा प्रशमनां त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरी विनाशनां स्वाहा देव्युवाच स्वाहा वैवस्वतेन्द्रे प्राप्ते अष्टाविंशतिमे युगे शुम्भो शुम्भो देवान्यान् वत्पुच्छेदे महासुरो स्वाहा नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततो नशिष्यामि विन्ध्याचलनिवासिने स्वाहा पुनरप्यति रौद्रेण रूपेण पृथ्वीतले अवतीर्यानिष्यामि विप्रसिद्धां सुदानवान् स्वाहा स्वाहा बोलो तन्मासुरान् रक्तदन्ता भविष्यन्ति दाढीमिकोसमोपमाः स्वाहा ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः दुबन्धो व्याहरिष्यन्ति सततं रक्तदन्तिकां स्वाहा भूय शतवार्षिक्यामना वृष्टं मनं वसी मुनिभिः संस्था भूमौ सम्भविष्यामि योनिजा स्वाहा तथा सतेन नेत्राणां निरीक्षिष्यामि यन्मुनिं कीर्तयिष्यन्ति मनुजाः सदा क्षेमेति मां ततः स्वाहा ततोऽहमखिलं लोकमत्मदेह समुद्भवैः भरिष्यामि सुरासाक्तैरावृष्टे प्राणधारकैः स्वाहा शाकं भरेति विख्यातिं तदा यस्याम्यहं भवेत् तत्रैवाचा वदिष्यामि दुर्गमाख्यं महासुरां स्वाहा दुर्गा देवी विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले स्वाहा रक्षासि भक्षयिष्यामि मुनीनां दानकारणात् तदा मां मुनयः सर्वे दुत्यनम्रात्ममूर्तयः स्वाहा भीमा देवी विख्यातं तन्मे नाम भविष्यति यदा रुणाख्यस्ते लोके महाबाधं करिष्यते स्वाहा तदाहं रामरं रूपां कृत्वा सङ्घे षट्पदां त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरां स्वाहा रामृते च मां लोकाः शन्ते सर्वदा इदं यदा यदा बाधादानवत्था भविष्यति स्वाहा तदा तदावतिर्याहं करिष्याम्यरिसंशयम् ॐ स्वाहा शरणागतदीनार्ता परित्राणापरायणे सर्वस्याते हरे देवी नारायणी नमोस्तुते स्वाहा बोल श्री कुलदेवी माता की जय चालू वेद्यो दामसमप्रभां मृगवते स्कन्दस्थितां भीषणां कन्याभिकरवालखेटविलसात् दास्ताभिरासेवितास्ते चक्रगदाशिखेटविशिखा चापं गुणं तर्जने बिभ्राणां मण्डलात्मिकां ससीद
विच्चे स्वाहा ओम ऐं ह्रीं क्लीं चामुण्डायै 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 विच्चे स्वाहा स्वाहा बोल जो बता ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा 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 ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्वाहा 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 ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे हरि ओम ओम अग्निवायु सूर्यभ्यो नमः स्वाहा ह्रीं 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 अग्निवायु सूर्यभ्यो नमः स्वाहा स्वयं सेवक भाइयों બધે ફૂલ પહોંચાડી આપજો ઓમ હ્રીમ અગ્નિવાયુ સૂર્યભ્યો નમઃ स्वाहा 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 फूल देवा मोकल બે જણા સૂર્યભ્યો નમઃ स्वाहा હ્રીમ અગ્નિવાયુ સૂર્યભ્યો નમઃ स्वाहा ચકલામાં જોઈ ઓમ હ્રીમ અગ્નિવાયુ સૂર્યભ્યો નમઃ स्वाहा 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 હ્રીમ અગ્નિવાયુ સૂર્યભ્યો નમઃ स्वाहा
स्वाहा ह्रीं अग्निवायु सूर्यभ्यो नमः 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 स्वाहा बोलो ह्रीं अग्निवायु सूर्यभ्यो नमः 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 एक फूल अग्नि नारायण भगवान पास मूकी जाओ उत्तर पूजनार्थे गंधाक्षत पुष्पाणि समर्पयामि पाछी आहुति आपता जाओ ओम भूः स्वाहा ओम अग्नये स्विष्टक गुरुते स्वाहा ओम भूः स्वाहा ओम भुवः स्वाहा ओम स्वः स्वाहा ओम भूर्भुवः स्वः स्वाहा ओम अग्निवरुणाभ्यां स्वाहा ओम अग्नेयसे स्वाहा ओम वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्भ्यः स्वर्गेभ्यश्च स्वाहा ओम वरुणाय आदित्यादितये स्वाहा ओम प्रजापतये स्वाहा ચાલો તમને નૈવેદ્યનો પડિયો આપેલો છે એ બ્રાહ્મણ જે બાજુ બેઠા છે ત્યાં બાજુ પાળી ઉપર નીચે વચ્ચેની પાળીએ રાખવાનો છે વચ્ચેની પાળીએ બ્રાહ્મણ બેઠા છે ત્યાં રાખવાનો છે એના ઉપર પુષ્પ પધરાવી જાઓ બધા અહીંયા 3 નૈવેદ્ય પણ મૂકેલા છે એ બધા નિવેદ ભર્યા છે અને પગે લાગી જવાનું છે એના ઉપર એક એક પુષ્પ પધરાવી જાઓ એ પડિયાની અંદર एक एक पुष्प पधरावी जाओ आपो ने आ बाजू देने भाई ले तो पधराई दे तो
આવો આવો બાન આવો બસ ચાલો ત્યાં પડિયાને પગે લાગો એ ભીરગંધા સ્થાપિતેભ્યો નમઃ ક્ષેત્રપાલેભ્યો નમઃ દિક્પાલેભ્યો નમઃ એ ભીરગંધાદિ ઉપચારૈઃ त्वामहं पूजयामि આસાદિદ્વલિમ સમર્પયામિ પાણીની ચમચી હાથમાં રાખો એ પાણીનું ટીપું જે છે એ અગ્નિનારાયણ ભગવાનની પાસે આગળ પુધરાવી જાઓ આસાદિદ્વલિમ સમર્પયામિ ભૂભો દિક્પાલ દેવાહ હાથ જોડી પ્રાર્થના કરી બોલો મમ मम સકલ सकल કુટુંબસ્ય कुटुम्बस्य અભ્યુદયમ अभ्युदयं ગુરુધ્વમ गुरुध्वं આયુકર્તારઃ ક્ષેમકર્તારઃ शान्तिकर्तारः पुष्टिकर्तारः तुष्टिकर्तारः निर्विघ्नकर्तारः कल्याणकर्तारः वरदाः फलदाः भवत અનેન બલિદાનેન દિક્પાલ સ્થાપિત ક્ષેત્રપાલાહ પ્રિયતા નમઃ હવે બધાને એક એક પાંદડું આપેલું છે નાગરવેલના પાંદડા એક એક આપેલા છે એ પાંદડું શ્રીફળની ઉપર રાખવાનું છે અને શ્રીફળ લઈને ઊભા થઈ જવાનું છે બધાએ પાંદડું શ્રીફળની ઉપર રાખવાનું છે અને શ્રીફળ લઈને ઊભા થઈ જવાનું છે એ ભગવાનને તમારે નીચે સુવડાવી દેવાના છે વેદી ઉપર ભગવાન જો શ્રીફળના ટેકે હોય તો વેદી ઉપર સુવડાવી દેવાના છે શ્રીફળ લઈ અને ઊભા થઈ જાઓ બેનો હાથ અડાડી રાખો કુળ કુટુંબના બધા ભાઈઓ વડીલો માતાઓ બહેનો દીકરાઓ ચલો ગણેશ્વર મહાદેવની જય ફરીવાર ગણેશ્વર महादेव की जय બાબુજી મહારાજ महाजनी जय કુળદેવી महाजनी जय સનાતન धर्मनी जय ઋષિરુવાચ શક્રાદય સુરગણાનિ હતેતિ વીર્યે તસ્મિन् દુરાત્મનિ સુરારિબલે ચ દેવ્યઃ ताम्रोटवो प्रणतिरम्रशिरोधरां सावाग्विप्रहसपुलगोत्कमचारुदेहा व्यायया ततमिदं जगदात्मशक्त्या निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्या भक्त्यानदास्मविददाति शुभानि दाना या प्रभावमतुलं भगवाननन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलं च साचण्डिकाखिलजगत्परिपालनाय नाशाय च शुभवयस्य मतिं करोतु या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धासदाङ्कुलजनप्रभवस्य लज्जातां परिपालय देवि विश्वाम् वर्णयाम तव रूपमचिन्त्य मेतात् किं चातिवीर्यम सुरक्षयकारि भूरि किं चाहवेषु चरितानि तवद्भुतानि सर्वेषु देव्यसु देवगणादिकेषु हेतुः समस्त जगतां त्रिगुणाभिदोषैर्नग्न्यार्यसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदं सभूतामव्याकृता हि परमा प्रकृतिस्वमद्या यः समस्त सुरदा समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहा दिवे पितृगणस्य च तृप्तिहेतोरुच्चार्यसे त्वमजैव जनेष्वदा च हेतुरविचिन्त्य महाव्रता त्वामभ्यस्यसे सुनियतेन्द्रिय तत्त्वसा मोक्षार्थे मुनिभिरस्तसमस्तदोषैर्विद्यासिता भगवती परमाहि देवी शब्दात्मिका सुमलार्घ्य जुषां निदान मुद्गीतरम्य पदपाठवतां च सां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री दासि देवी विदिताखिल शस्त्रसारा दुर्गासि दुर्गभवसागर नौरसङ्ग श्रीकैटभार्यदैककृतादिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा षट्सहस्रमलं परिपूर्णचान्द्रं बिम्बानुकारि कनकोत्तमकान्तिकान्त अत्यद्भुतं पर्वतमादरुषादधापे वक्रं विलोक्य सादा महिषासुरेण धार्मिक भाई पाणी पाजो हाँ पाणी पाजो ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यस्त एव निवृत्तात्मजवृत्यदारा येषां सदा प्रियेदा भवति प्रसन्ना ज्ञानि देवि सकलानि सदैव कर्माण्यत्यादतः प्रतिदिनं सुकृतिं करोति स्वर्गं प्रयाति ततो भवति प्रसादा लोकत्रये विफलदाननु देवि तेन स्मृता हरिषिभिः
मशेष जंतो स्वस्ति स्मृतामतिमतीव शुभम ददासि दारिद्र्यदुःखभयहारिणिकत्वदान्या सर्वोपकारकरणाय सदा द्रचेता रहते जगदुपैति सुखम तथैते कुर्वन्तु नाम नरकाय चिराय वासः सङ्ग्रामभृत्यमधिगम्य दिवप्रयातो मत्वेदिनो न परितार्विणिहन्ति देवे त्वैव किं न भवति प्रकरोति भस्मा सर्वान् सुरान् ऋषेत्प्रणोषि शस्त्र लोकात् प्रयान्तुर्भवोऽपि शस्त्रबोधा इत्थं मतिर्भवति तेष्वपि तेति साध्वे प्रभानिकर विस्फुरणैस्तदो गृहेषु लग्रकान्तिनिवहेन दशो सुराणाम् यन्नागता विलयमौषमदिन्दुकाण्डा योग्याननं तव विलोकयतां तदेतात् वृत्तशमनं तव देवि शीलां रूपं तथैव तद्विचिन्त्य मतुल्यमन्यै वीर्यं च हन्तु तदेव पराक्रमाणां वेरिष्वपि प्रकटितेव त्वया त्वयेताम् એને ગામ થતો હશે બીજું કાંઈ નથી ગામ થાય છે બાપા ગામ થાય છે બહાર જવું છે ઘડીક હા તો શાંતિથી ખડગ પ્રભાનિકર વિસ્ફુરણૈસ્તદો ગૃહેષુ લગ્રકાન્તિનિવહેન દશો સુરાણાम् यन्नागता विलयमौषमदिन्दुकाण्डा योग्याननं तव विलोकयतां तदेतात् वृत्तशमनं तव देवि शीलां रूपं तथैव तद्विचिन्त्य मतुल्यमन्यै वीर्यं च हन्तु तदेव पराक्रमाणां वेरिष्वपि प्रकटितेव त्वया त्वयेताम् भवतु देस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि चित्ते कृपा समरनिष्ठुरता चन्द्राच्छादयेव देवि वरदे भुवनत्रयेवे तदखिलं रूपनाशनेन त्रातं त्वया समरमूर्धनि नीलादिवं रिपुगणा भयमप्यपास्तामस्माकमुन्मुदसुरारिभवं नमस्ते पाहिनो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन पाहि चापज्जानेश्वरेण च रक्ष प्रतिज्ञां च चण्डिके रक्ष ब्राह्मणेनात्मशूलस्य उत्तरस्यां तदेश्वरे यानि यानि रूपाणि त्रैलोक्ये विचरन्ति यानि चार्यघोराणि ते रक्षास्मदता भुवा शूलागदादीनि यानि चास्त्राणि कलापल्लवसङ्गीनि ते रस्मान् रक्ष सर्वतः उवाच एवं तु दासुरैर्दिव्ये कुशोभेन तरोद्भवे जगदां दात्रे तथा गन्धानुलेपनैः भक्त्या समस्ते द्विदशे दिव्ये धूमे स्तुतोऽपिता प्रसाद सुमुखी समस्तान् प्रणतां सुरा देव्युवाच त्रिदशां सर्वे यदमत्तोऽभिवाञ्छिता देवावचो त्यां कृतं सर्वं न किञ्चिदवशिष्यते यदा शत्रुरस्माकं महिषासुरः चापि वरोदेय त्वयास्माकं महेश्वरी संस्कृता दन्नो इंसेदा परमापदः समर्थ्यस्तवीरेभिः त्वं तौ सत्यमलानने तस्य वित्तर्य भवेदनदारादि सम्पदा प्रसन्ना त्वं भवेदात् सर्वदा ऋषिरुवाच साधितार्देवी जगतोर्धे तथा तथेदुत्वात्रकाले बभूवन्तरिदानुपा तत्कथितं भूपा सम्भूदासा यथा देवी देवशरीरेभ्यो जगत्त्रयैतेषिणे पुनश्च गौरीदेहात् सा समुद्भूता यथा वदाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः क्षणाय च लोकानां देवानामुपकारिणे त्वष्ट्वामयाख्यातां यथा वत्कथयामि ते वदमेव विकरेण वहायिकमोर्जघोषचक्रदो શ્રીફળ લાડવાની જેમ પકડી અને અંદર અગ્નિમાં મૂકી દો સ્વાહા સ્વાહા બોલ શ્રી કુળદેવી માતાની જય. હવે ઘીની તપેલી હાથમાં લઈ ઝીણી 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 ઘીની ધારા કરતા જવાની છે ઘીની તપેલી હાથમાં લઈ લેવાની છે હાથ ઊંચો રાખવાનો છે કોઈ દાજો નહીં એનું ધ્યાન રાખજો કોઈ દાજો નહીં એનું ધ્યાન રાખજો હળવા હાથે પધરાવજો ओम विश्वेश्वरीं जगद्धात्रीं स्थिति संहार कारणीं निद्रां भगवतीं विष्णुर्तुलांस्य प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वमेव षट्कारस्वरात्मिका अक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता मात्रास्ता नित्यायानुच्चार्य विशेषतः देव संध्या सावित्री त्वं देवी जननी वरा त्वये यद्दायते विश्वं त्वये यत्सृजते जगत् यत्पाल्यते देवी त्वमस्यते च सर्वदा विशिष्टो सृष्टिरूपा त्वं तदेरूपा च पालने समति रूपान्ते जगदोऽस्य जगन्मये महाविद्या महामाया
महामेधा महास्मृतिः महामोहाजबोधि महादेवी महासुरे प्रकृतिं च सर्वस्य गुणत्रय विभाविने कालरात्रिर् महारात्रिर् मोहरात्रिश्च दारुणा त्वं श्री त्वमेश्वरी त्वं ह्रीं त्वं बुद्धिर्बोधलक्षणा चापुष्टिता दुष्टित्वं शान्तिक्षान्तिरेव खड्गिनी शूलिनी घोरा गदिनी जगनी तथा किनी चापिनी बाणाभुषुण्डी परिघायुधा सौम्य सौम्य तथा शेष सौम्य व्यस्वति सुन्दरे परापराणां परमात्ममेव परमेश्वरे यच्च किञ्चित् करितवस्तु सदसद्वाग्लात्मिके सर्वस्य शक्तिः सत्त्वं किं स्तूयते यया द्वया जगत्सृष्टा जगत्पातिरयो जगात् निद्रावशं निदाकस्त्वां सोतुमीश्वरः विष्णुः शरनिग्रहण महमीशानेव च तास्ते तत्त्वागस्तोतुं शक्तिमान् भवेत् त्वं मित्तं प्रभावे स्वेरुदारे देवि संस्तुता तो दुरादर्शावसुरो मधुकैटभो प्रबोधं च जगत्स्वामिने यदा पच्युतो लघु भूतश्च अन्तमेतो महासुरो બેસી જાઓ દાદાને બહાર લઈ જાઓ દાદાને બહાર લઈ જાઓ હા હા જી આવો હવે તમારી ફૂલવાળી થાળીની અંદર ઓલું કોડિયું મૂકી દેવાનું છે પડિયામાં કોડિયું છે ને એ તમારી ફૂલવાળી થાળીની અંદર મૂકી દો અને પ્રગટાવી દો આપણે આરતી છેલ્લી આરતી કરવાની છે બધાએ આમનામ જ ઊભા રહેવાનું છે આરતી પૂરી થઈ જાય પછી બધા છૂટા બધાએ એમને ઊભા રહેવાનું છે બહેનો બેસી ગયા ભલે બેસી ગયા ભાઈઓ બધા ઊભા છે તેમણે આમનામ ઊભા રહેવાનું છે આરતીના દર્શન કર્યા પછી બેસી જાય એ જૂની વાટ કાઢી અને નવી વાટ મૂકી દેજો તમારી થાળીમાં તમને વાટો આપેલી છે આરતી પ્રગટાવી હળવા હાથે આરતી ઉતારશો હરિઓમ હાલો અરે કોઈ અંદર જવાનું નથી હો ના ના એ જૂના વસ્ત્રો છે ઈ કાઈ વાંધો નહીં લા કેની છે જૂના વસ્ત્રો છે યજમાનોએ પહેરેલા ના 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 હા ભાઈ જૂના ઈ તમારે જેને દેવા હોય એને એમને દેવાના આપી દેવાના બ્રાહ્મણને કાંઈ દેવાનું નથી હા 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 બ્રાહ્મણને જમવાને રોકડા બેજ ચાલો ભાઈ બધાએ આરતી પ્રગટાવી દીધી હશે હળવા હાથે આપણે ભગવાનની આરતી ઉતારી જવાની છે કે દીવડા જગમગ જગમગ થાય દીવડા જગમગ જગમગ થાય આરતી ગણેશ્વર મહાદેવની થાય દીવડા જગમગ જગમગ થાય આરતી ગણેશ્વર મહાદેવની થાય દીવડા જગમગ જગમગ થાય આરતી કુળદેવી માતાની થાય આરતી કુળદેવી માતાની થાય આરતી બાબુજી મહારાજની થાય દીવડા જગમગ જગમગ થાય આરતી બાબુજી મહારાજની થાય દીવડા જગમગ જગમગ થાય આરતી કૈલાસ શિખર પર થાય આરતી કૈલાસ શિખર પર થાય આરતી ના ગણપતિ ગુણ ગાય દીવડા જગમગ જગમગ થાય આરતી ના ગણપતિ ગુણ લાગાય દીવડા જગમગ જગમગ થાય આરતી અવધપુરી માતાય આરતી અવધપુરી માથાય આરતી સિયાવર રામજીની થાય આરતી સિયાવર રામની થાય આરતી ના હનુમાન ગુણ લાગાય દીવડા જગમગ જગમગ થાય આરતી ના હનુમાનજી ગુણ લાગાય દીવડા જગમગ જગમગ થાય આરતી બાબુજી ધામ માથાય આરતી બાબુજી ધામ માથાય આરતી ના રાજપૂત ગુણ લાગાય દીવડા
જગમગ જગમગ થાય આરતીના રજપૂતો ગુણડા ગાય દીવડા જગમગ જગમગ થાય પ્રભુ મારી ભૂલ ચૂક કરજો માફ પ્રભુ મારી ભૂલ ચૂક કરજો માફ વાલા મારી ભૂલ ચૂક કરજો માફ વાલા મારી ભૂલ ચૂક કરજો માફ હરિ તને લડી લડી લાગુ પાય દીવડા જગમગ જગમગ થાય હરિ તને લડી લડી લાગો પાય દીવડા ઝગમગ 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 થાય કર્પૂર ગૌરમ કરુણાવતારો સંસાર સારમ ભુજગેન્દ્રહારમ સદાવચંદન વિદ્યારવિંદે દેવં ભવાની સહિતમ નમામિ મંગલમ ભગવાન વિષ્ણુર્મંગલમ ગરુડધ્વજા મંગલમ પુનરેકાક્ષ મંગલાય તનો હરિ સર્વમંગલ મંગલ્યે શિવ સર્વાર્થ સાધિકે શરણ્યે ત્રંબકે ગૌરી નારાયણી નમોસ્તુતે રિદ્ધિ દસિદ્ધિ દે અષ્ટવંધિ દે વંશમાં વૃદ્ધિ દે વાકવાણી હૃદયમાં જ્ઞાન દે ચિત્તમાં જાન દે અભય વરદાન દે શંભુરાની મારા દુઃખને દૂર કર સુખ ભરપૂર કર આશા સંપૂર્ણ કર દાસ જાણી સજ્જન જોહિત દે કુટુંબ જોહિત દે જમાહિત દે મા ભવાની દુર્ગા કાત્યાયની ચંડી महिषासुरमर्दिनी दीपमाला प्रयास्यामि सुपिता वरदा भवानी खम्बा खम्बा रे मार कुलना कुलदेवी माता प्रेमे उतार उतारी आरती माँ शक्ति स्वरूपे जगमावास कुलदेवी माता प्रेमे उतारो तारी आरती शक्ति स्वरूपे जगमावास कुलदेवी माता प्रेमे उतार उतारी आरती खम्बा खम्बा हो मारा कुलना कुलदेवी माता प्रेमे उतारो तारी आरती द्वादश ज्योतिनी आरती जे भावे गाशे भण शिवानंद स्वामी सुख संपत्ति दासे बोलो हर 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 महादेव हर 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 महादेव हर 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 महादेव पार्वती वदय हर हर महादेव महाराज श्री गणेश्वर महादेव के जय देवी मात के जय श्री बाबूजी महाराज राज के जय सनातन धर्म जय एक बार उमाकांत स्मरण विधेयम नमः पार्वतीदेव जय हर हर महादेव તમારી જેટલી પેઢીઓ જ્યાં સુધી પૃથ્વી ઉપર રહે ત્યાં સુધી આવો ને આવો તમારો બધાનો સમભાવ રહે અને બધા સાથે ખૂબ આનંદ કરો એવા આશીર્વાદ. ચાલો આરતી નીચે મૂકી જાઓ. પાણી ભાવ ભગવાનને આરતી આપો તમે લોકો આરતી લો માથે હાથ ફેરવીને પાણી પાન. માથે હાથ ફેરવીને પાણી પાન. તમે લોકો આરતી લઈ લો હાથ ધોઈ નાખો બધા ઊભા રહેજો, કોઈ જતા ન રહેતા. સાંભળો બધા, આપણા 3 દિવસનો યજ્ઞ સંપન્ન થઈ ગયો છે. હવે કોઈએ 5 નિયમો આપેલા છે. મેં તમને 5 નિયમો આપેલા છે. એ નિયમો બધાના આજે પૂરા થઈ ગયા છે. એ કોઈ નિયમોએ હવે કોઈએ પાળવાના નથી. પહેલું. નેક્સ્ટ, કોઈએ તમને કદાચ કોઈ જગ્યાએ ક્યાંય એવું કીધેલું હોય
કે તમારું પિતૃ કાર્ય બાકી છે તો એ પિતૃ કાર્ય તમારું આખા કુળ કુટુંબનું હવે પૂરું થઈ ગયું છે, એટલે એ વિષયની અંદર હવે તમારે પડવાની જરૂર નથી. બીજું, ત્રીજું, હવે પછી કોઈ પણ પ્રકારના મનની અંદર ક્યારેય પશોપેશ રાખવાના નથી. વાર્ષિક તમારે પિતૃઓના રાજીપા માટે કંઈ કદાચ કરવું હોય, શ્રાદ્ધ કરવું હોય, નારાયણ બલિ કરવું હોય કે ત્રિપિંડી શ્રાદ્ધ કરવું હોય તો એ બધી છૂટ. બાકી તમે કોઈ જગ્યાએ ક્યાંય માગે છે, કોઈ બોલે છે, કોઈ કહે છે, આવા વિષયની અંદર પડવાની જરૂર નથી. માતાજીનો વાર્ષિક એક હવન કરો એવી મારી આશા ખરી કે ભાઈ તમે બધા આવી રીતે જેમ ભેગા થયા છો એવી રીતે વાર્ષિક એક વખત બધા ભેગા થાવ, સત્સંગ કરો, ભોજન કરો અને માતાજીના ગુણ લાગાવ, એકાદો હવન કરો, માતાજી રાજી થાય, તમારા વડીલો રાજી થાય અને તમે બધા એકબીજાને ઓળખો, તમારા દીકરા બધા જે છે એ પણ એકબીજાને ઓળખતા થાય. આવો વાર્ષિક એક સમયો કરવો. હવે બીજા કોઈ પણ પ્રકારના કાંઈ પ્રશ્નો હોય તો હું હજી બેઠો છું, કાંઈ ચિંતા નથી, પણ હવે કોઈએ ચોખાની બાધા રાખવાની નથી. બધાએ આજથી જમી લેવાનું છે. નૈવેદ્ય જે તમને ભોજનમાં ભાત રાંધ્યા છે એ બધાએ જમવાના છે, પહેલું. બીજું, હવે કોઈએ પીપળે પાણી રેડવાનું નથી. ત્રીજું, હવે કોઈએ કુલેર પધરાવવાની નથી. ચોથું, હવે કોઈએ સાંજે દીવો પણ કરવાનો નથી. પછી માતાજીનો દીવો આડી કે ઊભી વાટ એ બધી આપણી માનસિકતાનો ખલલ છે. તમે અખંડ દીવો કરો અને એની અંદર ચાકી હોય તો એમાં તમે વાટ મૂકો, એ ઊભી છે કે આડી? હવે એ તો પ્રશ્ન ખબર જ નથી એને ઊભી કહેવાય કે આડી કહેવાય. એ ઘર જે નવો નવો પરણ્યો હોય ને એને આવડી બધી ચિંતા હોય આડી ઊભીનો. આપણે એમાં કઈ પડવાની જરૂર નથી. બધા સીધી વાટના દીવા કરજો. બહેનો ને કહી દીધું ને ભાઈઓ ને કહી દીધું, મહેરબાની કરીને કોઈ આડું થવું જ નહીં. આડી વાટના દીવાનું નામ જ નહીં લેવાનું, ઊભી વાટના જ દીવા થાય બધા. આડી ઊભીનો વહેમ છે એ બધો કાઢ નાખો, બરાબર? બધા ઊભી જ વાટના દીવા કરવાના. સાંજે ઓલો દીવો 4 થી 6 માં કરવાનો કીધો છે એને બંધ કરી દેવાનો છે, એની કોઈ હવે જરૂરિયાત નથી. બધા નિયમો આજથી છૂટા. બધાએ બધા જ પ્રકારના ભોજન કરવાની છૂટ છે. બીજી કોઈ પણ બાધાઓ માનતાઓ લીધેલી હોય તો એ પણ બધી અહીંયા માતાજીને 2 હાથ જોડીને પ્રાર્થના કરીને, ગણેશ્વર મહાદેવને પ્રાર્થના કરીને એ પણ છોડી દેવાની છે. હવે બધાએ જો કોઈની દીકરીઓ આવી જ હોય તો તેઓ તેમને છેડાછેડી છોડાવવા માટે બેન દીકરીઓને બોલાવી અને છેડાછેડી છોડાવી નાખે. આપણો યજ્ઞ અહીંયા સંપન્ન થયો છે.